श्रीगुरुभ्यो नमः। कृष्णं वन्दे मन्त्रपाशधरं दिव्याप्रकाशतिं शिखाबन्धत्रयोपेतं भैक्षिणीमन्त्रकरार्चितं तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे भजविराट्चक्रवर्तिनं श्रीगुरुभ्यो नमः। अस्मिन् पर्वणि व्यासतीर्थैः विरचिते न्यायामृते अपच्छेदवैषम्यप्रकरणम् इति प्रकरणमस्ति। तत्र वाक्यार्थसभा प्रचलति। तत्र अध्यक्षस्थानम् अलङ्कुर्वद्भ्यः न्यायवेदान्तादि शास्त्रेषु पारदर्शिभ्यः हरि आचार्येभ्यः भूयांसि नमांसि स्वागतं च। आचार्याः स्वागतम्। एवं सत्यनारायणाचार्येभ्योऽपि स्वागतम्। आचार्याः स्वागतम्। तथा कल्कूरु गरुडाचार्येभ्यः एवं रघुवीराचार्यचन्दी आचार्येभ्यश्च स्वागतं व्याहरामि। आचार्याः स्वागतम्। एवं ये वाक्यार्थे भागं वहन्ति अस्मद्विद्यापीठीयाः जयतीर्थविद्यापीठीयाश्च तेभ्यश्च विद्यार्थिभ्यः स्वागतं व्याहरामि। अन्येभ्यश्च श्रोतृभ्योऽपि स्वागतं व्याहरामि। इदानीम् आचार्याणाम् अनुमतिं स्वीकृत्य सभा प्रारम्भः। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे भजविराट्चक्रवर्तिनं श्रीगुरुभ्यो नमः। विश्वं मिथ्या दृश्यत्वात् इति अद्वैतिभिः अनुमानम् उक्तं। तस्य प्रत्यक्षेण सङ्घटः इत्यादि प्रत्यक्षेण बाधः उक्तः। इदानीं भामतिकारः एवं वदति, अनुमानस्य प्रत्यक्षेण न बाधः किन्तु प्रत्यक्षस्य अनुमानेन बाधः भवति इति। कथमित्युक्तौ अपच्छेदं प्रत्यक्षागमयोः विचारः न प्रत्यक्षागमयोः विचारः। सङ्घटः इत्यादि प्रत्यक्षम् आगमेन बाध्यते इति कथमित्युक्तौ अपच्छेदन्यायेन। किं नाम अपच्छेदन्यायः इत्युक्तौ पूर्वदौर्बल्यं प्रकृतिवतो इति सूत्रे तन्निरूपितं वर्तते। पौरापर्यं पौरापर्ये पूर्वदौर्बल्यं प्रकृतिवतो इति सूत्रे निरूपितं वर्तते।
ज्योतिष्ठोमयागप्रकरणे बहिष्वमानं प्रसर्पताम् अध्वर्यं प्रस्तोता अन्मालकते प्रस्तोतारं प्रतिहर्ता प्रतिहर्तारम् उद्गात उद्गातारं ब्रह्मातं यजमानः इति क्रमेण उत्तरस्य कक्षं गृहीत्वा पूर्वः गन्तव्यः इति नियमः वर्तते। तत्र अपच्छेदे सति प्रायश्चित्तं निरूपितं वर्तते। यदि प्रतिहर्तप्रच्छेदः भवति तदा सर्ववेशदानं कर्तव्यम्। एवं यदि उद्गात्रप्रच्छेदः भवति तर्हि अदक्षिणाकयागः कर्तव्यः। तदनन्तरं पुनः यागः कर्तव्यः। तत्र पूर्वस्मिन् यागया दक्षिणा दातव्या तद्देयम् इति प्रायश्चित्तं निरूपितं वर्तते। इदानीम् अत्र संशयः किं कः इत्युक्तौ प्रतिहर्तप्रच्छेदनिमित्तं सर्ववेशदानं कर्तव्यं वा उत क्रमेण अपच्छेदे नाम प्रथमतः प्रतिहर्तप्रच्छेदः भवति तदनन्तरम् उद्गात्रप्रच्छेदः भवति तदा प्रतिहर्तप्रच्छेदनिमित्तं सर्वस्वदानं कर्तव्यम् उत उद्गात्रप्रच्छेदनिमित्तम् अदक्षिणाकयागः कृता पुनः यागः कर्तव्यो वा इति संशयः। अतः पूर्वपक्षः सर्ववेशदानमेव कर्तव्यम् इति। कुतः इत्युक्तौ असञ्जातविरोधि उपक्रमस्य प्राबल्यात् उपक्रमः नाम प्रतिहर्तप्रच्छेदनिमित्तं सर्वस्वदानं तदेव कर्तव्यमिति पूर्वपक्षः। सिद्धान्तस्तु उत्तरस्यैव प्राबल्यमिति। कुतः इत्युक्तौ न अनुपमृत्य पूर्वं न अनुपमृत्य तद्विरोधि उत्तरमुत्पत्तिमर्हति इति नियमस्य सत्त्वात् उत्तरं पूर्वं बाधित्वा एव प्रवर्तते इति कृत्वा उत्तरस्यैव प्राबल्यं वर्तते। अतः परेण पूर्वं बाध्यते नाम अदक्षिणाकयागेन सर्वस्वदानं बाध्यते। तथैव प्रकृते अपि उत्तरवर्ती अदाक्षिण्येन सर्वस्वदानं बाध्यते। तथैव प्रकृते अपि आगमेन प्रत्यक्षं बाध्यते इति बाध्यते इति। प्रथमतः प्रत्यक्षम् आगमः बाधते आगमेन बाध्यते प्रथमतः प्रत्यक्षं भवति तदनन्तरम् अनुमानं प्रवर्तते आगमः प्रवर्तते इति कृत्वा उत्तरस्यैव प्राबल्यात् आगमेन प्रत्यक्षं बाध्यते इति प्रत्यक्षस्य सत्त्वे एव अनुमाने पक्षनिश्चयः भवति। अतः आगमनिश्चयः तत्र अनुमाने पक्षनिश्चयार्थं प्रत्यक्षसापेक्षता अस्ति। आगमस्य प्रत्यक्षसापेक्षत्वं आगमो नाम शब्दः प्रत्यक्षः एव शब्दः प्रत्यक्षेण विद्यते इति कृत्वा प्रत्यक्षस्यैव पूर्वत्वं वर्तते। अतः तस्य दौर्बल्यम् उत्तरस्यैव प्राबल्यम् इति कृत्वा परेण पूर्वं बाध्यते इति। श्रीगुरुभ्यो नमः। हरिः ओम्। यदुक्तं पूर्वम् अनुमानं प्रत्यक्षेण बाध्यते इति अपच्छेदन्यायेन बाध्यते इति तद् न समीचीनम् इति न्यायामृतकारैः उच्यते। तथा हि तत्र अपच्छेदन्याये तावत् पूर्वस्य शास्त्रस्य पूर्वत्वात् दौर्बल्यम् उत्तरस्य शास्त्रस्य उत्तरत्वात् प्राबल्यमिति। किन्तु प्रत्यक्षं तावत् पूर्वत्वात् प्रबलं न किन्तु उपजीव्यत्वात् प्रत्यक्षं प्रबलम्। अपच्छेदन्याये तु पूर्वम् उत्तरशास्त्रस्य उपजीव्यं न भवति इति कृत्वा वैषम्यं वर्तते। प्रथमवैषम्यं। द्वितीयवैषम्यं तावत् चत्वारि तत्र पूर्वस्य शास्त्रस्य नाम यदि उद्गाता अपच्छिद्यात् यदि प्रतिहर्ता अपच्छिद्यात् तर्हि सर्वविधं दद्यात् इति पूर्वशास्त्रस्य उत्तरशास्त्रेण यदि उद्गाता अपच्छिद्यात् तर्हि अदक्षिणं यज्ञम् इष्ट्वा तेन पुनर्यजेत इति उत्तरशास्त्रेण अत्यन्तवादः नास्ति। किन्तु क्वचित् स्थले अवकाशः वर्तते। तत्र नाम यदि प्रतिहर्ता केवलं प्रतिहर्ता अपच्छेदः भवति तदा तस्य नाम
दानकयागस्य अवकाशः वर्तते। एवं युगपत् अवच्छेदः भवति तदापि सर्वस्वदानकयागस्य अवकाशः वर्तते। नाम तत्र विकल्पः तत्र विप्रतिषेधे विकल्पः स्यात् इति विकल्पः उक्तः। एवं क्रमेण अपच्छेदः नाम प्रथमम् उद्गात्रपच्छेदः तदनन्तरं प्रतिहस्त्रापच्छेदः तदापि तादृश सर्वस्वदानकयागस्य अवकाशः वर्तते। किन्तु यदि प्रथमं प्रतिहस्त्रापच्छेदः तदनन्तरम् उद्गात्रपच्छेदः तदा सर्वस्वदानकयागस्य उत्तरशास्त्रेण अदक्षिणकयागेन बाधः वर्तते। अदक्षिणया बाधः वर्तते। किन्तु अत्र प्रत्यक्षानुमानयो तावत् नाम अनुमानेन प्रत्यक्षस्य अत्यन्तबाधः वर्तते। नाम प्रत्यक्षस्य क्वचित्स्थलेपि अवकाशः नास्ति। अतः अत्र वैषम्यं वर्तते। इदानीं वैषम्यद्वयं निरूपितम्। अत्र तृतीयं वैषम्यं वर्तते। पूर्वं किम् उक्तं, यदि प्रतिहर्त्रपच्छेदः भवति तदनन्तरम् उद्गात्रपच्छेदः भवति चेत् तत्र सर्वसुदानं न क्रियते इति कृत्वा तस्य बाधः इति एकस्थले एव बाधः वक्तुं शक्यते खलु इति प्रश्नः। तत्र बाधः वक्तुं न शक्यते एव कस्य सर्वसुदानस्य। कुतः इत्युक्ते तत्र किमस्ति, उद्गात्र अपच्छेदनिमित्तम् अदक्षिणाकं यागं कृत्वा तत्र पुनः यजेत तत्र तद्दद्यात् पूर्वस्मिन् दास्यन् स्यात् इति उक्तत्वात् पूर्वस्मिन् यागे या दक्षिणा दातव्या स एव दातव्या इत्यस्ति। तर्हि तत्र उद्गात्रपच्छेदनिमित्तात् तत्र अदक्षिणाकं यागं क्रियते, यागः क्रियते। तदनन्तरं यागान्तरे तावत् सर्वसुदानं क्रियते इति कृत्वा तदेव यागान्तरे तावत् दक्षिणा दीयते इति कृत्वा कार्यान्तरे निक्षेपः एव भवति न पुनः बाधः इति तृतीयं वैषम्यं वर्तते। नाम पुनः स एव यागः पुनः प्रयोगे दक्षिणारूपेण सर्वसुदानमेव क्रियते इति कृत्वा तत्र आरब्धयागः अदक्षिणाकत्वेन कृतः ततः पुनः प्रयोगे दक्षिणा दीयते। आरब्धः एव यागः अदक्षिणाकत्वेन क्रियते, स एव यागः पुनः क्रियते। तत्र पूर्वस्मिन् यागे या दक्षिणा दातव्या सा दक्षिणा देया। पूर्वस्मिन् यागे 1200 दक्षिणा देया किल? नैव, प्रथमतः ज्योतिष्ठोमयागः 1200 दक्षिणातः। यदि प्रतिहर्त्रपच्छेदः जातः तदा स एव यागः सर्वसुदानकः। तथा च पूर्वं यागः तावत् सर्वसुदानकः एव। अतः तदनन्तरम् उद्गात्रपच्छेदः जातः इति कृत्वा तत्र स एव यागः अदक्षिणाकत्वेन कृत्वा यागं कृत्वा तदनन्तरं पुनः स एव यागः क्रियते, तत्र सर्वसुदानं क्रियते इति कृत्वा तत्र बाधः भवितुं न शक्यते एव इति तृतीयं वैषम्यं वर्तते। चतुर्थम् एवमस्ति, अत्र शास्त्रयोः अप्रामाण्यं नास्त्येव इति। कुतः इत्युक्ते उपदृष्टान्ते तावत् बगरफलं वर्तते। तादृशबगरफले पूर्वं श्यामरूपमासीत्, तदनन्तरं रक्तरूपं भवति। तथा च रक्तरूपवेलायां तत्र श्यामरूपविषयकज्ञानस्य अप्रामाण्यं वर्तते वा? नास्ति। कुतः इत्युक्ते प्रथमतः श्यामरूपमासीत्, तथैव अत्र यदि प्रतिहर्त्रपच्छिद्यात् तर्हि सर्वसम्बद्ध्यात् इति वाक्यानुसारेण सर्वयागः सर्वसुदानकः आसीत्। उद्गात्रपच्छेदकालपर्यन्तं सर्वयागः सर्वसुदानकः आसीत् इति कृत्वा सर्वदा अप्रामाण्यं वक्तुं न शक्यते इति कृत्वा तत्र चतुर्थं वैषम्यं वर्तते। अतः तादृश अपच्छेदन्यायानुसारेण अत्र प्रत्यक्ष आगमस्थले तावत् आगमेन प्रत्यक्षस्य बाधः वक्तुं न शक्यते इति कृत्वा अत्र भवद्भिः उक्तं तद् असमीचीनम् इति निरूप्यते। दानस्य इति नोच्यते। आगमः प्रसक्तः। आगमयोः सर्वस्वदानं यद्वक्ति तद्वाक्यम् नाम अपारितार्थविषये उक्तम्। अत्र चतुर्थवैषम्ये तावत् तदस्ति। नाम तृतीयवैषम्ये अनुष्ठापकतरो बाधः उच्यते। अत्र भवद्भिः प्रत्यक्षस्य कथं वाच्यत्वं प्रतिपादितं चेत्
अपच्छेदन्यायसाम्यात् तत्र प्रत्यक्षस्य अपच्छेदन्यायसाम्यात् बाध्यत्वं प्रतिपादितमस्ति। कथमिति चेत् उक्तं तत्र प्रयोगान्तरस्य निक्षेपसम्भवात् प्रत्यक्षस्य तु यदि आगमेन प्रत्यक्षं यदि आगमेन बाध्यते तर्हि तस्य अत्यन्तबाधसद्भावात् तत्र प्रत्यक्षमस्ति वैषम्यमस्ति। अतः वैषम्यसद्भावात् यथा अपच्छेदन्याये परेण पूर्वस्य बाधः उक्तः तदा एवं वक्तुं नैव शक्यते अत्र इति उक्तं। परन्तु अत्र अस्माकं मते प्रामाण्यं द्विविधं, नाम तात्विकप्रामाण्यं पुनः व्यावहारिकप्रामाण्यं च इति। द्वैतिनां मते एवमस्ति। अतः भवद्भिः किम् उक्तं, अत्र प्रत्यक्षस्य यदि आगमेन बाधः स्यात् तर्हि अत्यन्तबाधः एव, कुतः उभयविधप्रामाण्यं भवद्भिः नाङ्गीक्रियते। अतः प्रत्यक्षस्य अप्रामाण्यमेव अस्ति, अत्यन्तबाधः अस्ति। यतः तत्र तु अत्यन्तबाधः नास्ति, कुतः प्रयोगान्तरस्य निक्षेपसम्भवात् तत्र अत्यन्तबाधः नास्ति इति उक्तं। परन्तु अत्र तत्र एकस्मिन् प्रयोगे एव तत्र किं विरोधः सम्पन्नः, नाम प्रथमप्रयोगे किं सर्वसदानं कर्तव्यं वा अथवा अदक्षिणाकं यागं कृत्वा तत्र पुनरजेत तत्र अदक्षिणागत्वं कर्तव्यं वा इति तत्र पूर्वम् प्रतिपादितं। परन्तु अत्र किमुच्यते इति चेत् तात्विकत्वांशे विरोधः। तत्र भवद्भिः किमुच्यते, प्रत्यक्षस्य तात्विकत्वं भवद्भिरपि अङ्गीक्रियते, अस्माभिः आगमस्य तात्विकत्वम् अङ्गीकृतमस्ति। तत्र प्रत्यक्षस्य इदानीं तात्विकत्वांशे विरोधः सम्पन्नः। अस्माभिः किमुच्यते इति चेत् तात्विकत्वांशे यस्य अभिप्रायः नाम तात्विकार्थग्राहित्वे इति वा तस्यैव तात्विकप्रामाण्यं तत्र किमुच्यते यदि आगमेन प्रत्यक्षस्य बाधः स्यात् तर्हि तात्विकत्वं त्यज्यते, अस्माभिः तात्विकप्रामाण्यं त्यज्यते। तत्र व्यावहारिकप्रामाण्यसम्भवात् अत्रापि सावकाशत्वमेव अस्ति। यदा भवद्भिः प्रयोगान्तरस्य निक्षेपः भवति इति कृत्वा अत्यन्तबाधो नास्ति, अतः वैषम्यमस्ति, अतः किं परेण पूर्वस्य बाधः इति उक्तम्। अत्र किं भवति चेत् अत्रापि अत्यन्तबाधः नास्त्येव। कुतः इति चेत् प्रत्यक्षस्य व्यावहारिकप्रामाण्यम् अस्माभिः अङ्गीकृतम्, अतः तात्विकांशस्य बाधो भवतु। नाम प्रत्यक्षस्य व्यावहारिकप्रामाण्यं नाम व्यावहारिकप्रामाण्यं नाम तादृशकाले यथावस्थित ज्ञेयविषये कार्यत्वं, नाम एतावत् ज्ञेयविषये कार्यत्वं नाम तात्विकप्रामाण्यं न। इदानीं ज्ञानकाले यथा दृश्यते घटः अस्ति, तादृशमेव ज्ञानम् अस्माभिः स्वीक्रियते, तदेव व्यावहारिकप्रामाण्यम्। अतः व्यावहारिकप्रामाण्यसद्भावात् तस्य तु दोषः नास्ति, अतः अत्रापि अत्यन्तबाधो नास्ति कृत्वा किम् अत्यन्तबाधः नास्ति, अतः साम्यमेव अस्ति इति कृत्वा पुनः प्रत्यक्षस्य बाध्यत्वं भवत्येव खलु। अस्य उत्तरद्वयं वर्तते। एवञ्च अपच्छेदन्यायसाम्यात् तदा वक्तव्यं यदि अत्र अत्यन्तबाधः स्यात् प्रत्यक्षस्य। परन्तु अपच्छेदन्याये यथा प्रयोगान्तरनिक्षेपसद्भावात् सावकाशत्वम् अङ्गीकृतम्, अत्रापि व्यावहारिकप्रामाण्यम् अस्माभिः स्वीक्रियते इति कृत्वा तदापि अतः अपच्छेदन्यायसाम्यात् अत्र पुनः दोषः भवत्येव। कथम्? अस्य उत्तरद्वयं वर्तते। तत्र कण्टकोद्धारकालैः एवम् उक्तं, तत्र मिथ्यात्वस्य सिद्धौ पारमार्थिकत्व व्यावहारिकत्व विभागः सिद्ध्यति। तादृशविभागस्य सिद्धौ मिथ्यात्वं सिद्ध्यति इति अन्योन्याश्रयः। कथम् इत्युक्ते, यदि मिथ्यात्वम् आगमेन सिद्ध्यति तदा प्रत्यक्षं व्यावहारिकसत्त्वं गृह्णाति, आगमः तु पारमार्थिकसत्त्वं निषेधति इति पारमार्थिकत्व व्यावहारिकत्व विभागः सिद्ध्यति। तादृशविभागस्य सिद्धौ आगमः पारमार्थिकसत्त्वमेव निषेधति, न तु व्यावहारिकसत्त्वम् इति वदामः। आगमस्य अपौरुषेयत्वात् विरोधिमानं न सहते, स्वतः एव तस्य आगमस्य न विरोधः उच्यते। प्रत्यक्षेण आगमस्य भवद्भिः किमुक्तम्, इदानीं प्रत्यक्षस्य व्यावहारिकत्वसिद्धौ तर्हि विरोधिमानः भावः तथा न। यदि आगमः नाम आगमेन यदा मिथ्यात्वं सिद्ध्यति तदा प्रत्यक्षं व्यावहारिकसत्त्वं गृह्णाति इति वदामः।
सत्ताद्वयं यदा मिथ्यात्वं सिद्ध्यति तदा सत्ताद्वयं सिद्ध्यति आगमेन निरङ्कुशेन प्रपञ्चस्य मिथ्यात्वे प्रतिपादिते सति तर्हि असस्या इति शङ्काया नैव व्यावहारिकप्रामाण्यमस्ति प्रपञ्चस्य व्यावहारिकत्वम् आगमेन पारमार्थिकत्वं निषिध्यते इति गतिकल्पनीया इदानीं सत्ताद्वयं सिद्ध्यति सत्ताद्वयसिद्धौ आगमस्य प्रामाण्यं तत् कथं सङ्कटः इति प्रत्यक्षेण सत्यं गृहीतं सत्यं च एकमेव आगमेन मिथ्यात्वं गृहीतं तर्हि सत्यत्वं भ्रष्टं तथा च प्रत्यक्षविरोधः आगमस्य मिथ्यात्वोक्तिरेव न युज्यते इति प्रत्यक्षस्य व्यावहारिकसत्त्वग्राहित्वात् विरोधो नास्ति इति विरोधशमनम् आगमेन पारमार्थिकत्वसत्त्वनिषेधः इत्येवं सत्ताद्वयसिद्धौ आगमस्य पारमार्थिकसत्त्वग्राह्यम् आगमस्य प्रापार्थिकसत्त्वग्राहित्वे तद्विरोधाभावः प्रत्यक्षस्य व्यावहारिकसत्त्वग्राह्यत्वं तयोः विरोधसिद्धिः इदमेव अनुवदतु अत्र आगमेन आगमः पारमार्थिकसत्त्वमेव निषेधति आगमेन मिथ्यात्वस्य सिद्धौ न प्रत्यक्षं व्यावहारिकसत्त्वमेव गृह्णाति प्रत्यक्षस्य बाधकत्वं वक्तव्यं वा अथवा आगमस्य बाधकत्वं वक्तव्यं वा प्रत्यक्षस्य आगम अपच्छेदन्यायस्य न्यायप्रकरणं तत्र परत्वात् आगमस्य प्राबल्यं तदा च तेन प्रत्यक्षस्य बाधः भवति तेन मिथ्यात्वं सिद्ध्यति ततः व्यावहारिकत्वम् अस्माभिः कल्प्यते आगमः प्रत्यक्षं बाधते इति उच्यते तत्रैव आगमेन मिथ्यात्वं सिद्ध्यति इत्युक्तं खलु आगमेन मिथ्यात्वस्य सिद्धौ प्रत्यक्षं व्यावहारिकसत्त्वं गृह्णाति इति वदामः इति खलु तदा एव अन्योन्याश्रयः वक्तव्यः आगमः पारमार्थिकसत्त्वमेव निषेधति न तु व्यावहारिकसत्त्वम् इति वक्तव्यं तदा मिथ्यात्वसिद्धिः तथा च मिथ्यात्वस्य सिद्धौ प्रत्यक्षं व्यावहारिकसत्त्वं गृह्णाति तत्सिद्धौ भवदुक्तरीत्या अपच्छेदन्यायस्य अत्र अवकाशः वर्तते कुतः प्रत्यक्षं व्यावहारिकसत्त्वं गृह्णाति इत्युक्तत्वात् तस्मिन् विषये आगमेन बाध्यत्वं प्रत्यक्षस्य नास्ति इति वक्तव्यम् अपच्छेदन्यायस्य अत्र अवकाशः वर्तते इति तदा वक्तुं शक्यते नाम प्रत्यक्षं व्यावहारिकसत्त्वं गृह्णाति तस्मिन् विषये आगमेन प्रत्यक्षस्य बाध्यत्वं नास्ति इति वक्तव्यं तदा अत्र अपच्छेदन्यायस्य अवकाशः वर्तते विरोधः वर्तते तदा तत्र प्रत्यक्षस्यापि तात्विकत्वं विरोधदशायां प्रत्यक्षस्यापि तात्विकत्वं पुनः आगमस्यापि तात्विकत्वमेव तत्र विरोधात् किं कर्तव्यम् इति प्रश्ने तत्र अपच्छेदन्यायसाम्यात् अस्माभिः परत्वात् आगमस्य परत्वात् बाधकत्वम् उच्यते तथा च बाधकत्वात् तेन मिथ्यात्वं सिद्ध्यति मिथ्यात्वे सिद्ध्यति तत्र व्यावहारिकत्वम् अस्माभिः कल्प्यते व्यावहारिकत्वे अन्याशः नास्ति संवादं कृत्वा पुनः तस्य आशयः एवमस्ति इदानीं भवन्तः अन्योन्याश्रयं सिद्धवत्कृत्य दोषं वदन्तः सन्ति अन्योन्याश्रयः नास्ति इति सः वदन्नस्ति कुतः इत्युक्तौ इदानीं द्वयोः प्रमाणयोः विरोधः सञ्जातः प्रत्यक्षस्य पुनः आगमस्य भवतां प्रत्यक्षस्य तात्विकप्रामाण्यमस्ति इति अभिमानमस्ति एतेषां मिथ्यात्वश्रुतेः तात्विकप्रामाण्यमस्ति इति अभिमानमस्ति इदानीं चर्चा इतः पूर्वं विचारः इदानीं प्रवृत्तः द्वयोः तात्विकप्रामाण्यं तु न सम्भवति विरुद्धविषयकत्वात् अतः एकस्य प्राबल्यं स्वीकृत्य बाध्यबाधकभावः निर्णयः वर्तते तदा अपच्छेदन्यायस्य सञ्चारः भवति यदा अपच्छेदन्यायसञ्चारो भवति तदा श्रुतेः प्राबल्यं जातम् उत्तरत्वात् तथा च उत्तरत्वात् श्रुतेः प्राबल्ये सिद्धे यदा प्रत्यक्षस्य बाधो भवति बाधे सति अनिवार्यतया व्यावहारिकप्रामाण्यं स्वीकर्तव्यं भवति
अतः व्यावहारिकप्रामाण्यं सिद्धवत्कृत्य मिथ्यात्वं साधयितुं न वयं प्रवृत्ताः। अतः विरोधे सति कश्चन न्यायसञ्चारेण कश्चन विचारः प्रवर्तनीयः वर्तते। न्यायः सञ्चारितः, तेन न्यायसञ्चारेण सिद्धस्तु अर्थः व्यावहारिकप्रामाण्यम्। अतः तदादाय अत्र मिथ्यात्वकथनमिति नास्ति। यदि तथा स्यात् तर्हि अन्योन्याश्रयः इति तस्य अभिप्रायः। अन्योन्याश्रयः परिचयः अन्योन्याश्रयः परिणतः इदानीं यथा अनुवृत्तः। तत्र अस्माभिः अन्योन्याश्रयः एवम् उक्तः। आगमः मिथ्यात्वं साधयति, प्रत्यक्षं तु व्यावहारिकसत्त्वं गृह्णाति इति चेत् तत्र अन्योन्याश्रयः उक्तः। आगमेन मिथ्यात्वस्य सिद्धौ तदा प्रत्यक्षस्य अत्र अवकाशः वर्तते, व्यावहारिकसत्त्वग्रहणे अवकाशः वर्तते इत्युक्तं। तदा अपच्छेदन्यायस्य अत्र अवकाशः वर्तते। तथा च प्रत्यक्षं व्यावहारिकसत्त्वं गृह्णाति इति यदा वदामः इत्युक्तौ आगमेन मिथ्यात्वस्य सिद्धौ तदनन्तरं पारमार्थिकत्व व्यावहारिकत्वविभागः सिद्ध्यति। तत्सिद्धौ च अपच्छेदन्यायस्य अत्र अवकाशसद्भावात् पुनः आगमेन मिथ्यात्वं सिद्ध्यति इत्यर्थः। आगमस्य बाधकत्वं सिद्ध्यति, परत्वेन बाधकत्वं सिद्ध्यति, तथा च आगमेन मिथ्यात्वं सिद्ध्यति इति विभागसिद्धौ मिथ्यात्वसिद्धिः इति अन्योन्याश्रयः उक्तः। तैः एवं परिहृतः। तत्र अस्माभिः प्रत्यक्षस्य व्यावहारिक ग्राहित्वं सिद्धवत्कृत्य अन्योन्याश्रयः उच्यते इति। परन्तु तथा न, तेषाम् अभिप्रायः आगम प्रत्यक्षयोः तात्विकत्वमेव वर्तते। प्रत्यक्षं यदा आगम प्रत्यक्षयोः तावत् तात्विकत्वमेव वर्तते। तयोः विरोधे सति किं कर्तव्यम्? उभयोस्तु तात्विकत्वं न सत्ये तथा च विरोधे सति किं कर्तव्यम् इत्युक्तौ तत्र अपच्छेदन्याय अनुसारेण अस्माभिः किं क्रियते चेत् परत्वात् आगमस्य बाधकत्वम् उच्यते। बाधकत्वे सिद्धे तस्य परत्वात् बाधकत्वे सिद्धे प्रत्यक्षं बाधते तदा च तेन मिथ्यात्वं सिद्धं। परत्वात् बाधकत्वं कथं सिद्धम्? अपच्छेदन्याये अपच्छेदन्याये तत्र परत्वात् बाधकत्वं प्रवर्तते। तथा च बाधकत्वे सिद्धे मिथ्यात्वं सिद्ध्यति। मिथ्यात्वानन्तरं तत्र अस्माभिः बाधकत्वम् उक्तं प्रत्यक्षस्य। पुनः तत्र किम् उक्तम्? अपच्छेदन्यायेन तत्र अत्यन्तबाधः वक्तुं शक्यते इत्युक्तम्। अतः तत्र तात्विकयोः उभयोः तात्विकयोः विरोधे सति अस्माभिः परेण पूर्वस्य बाधकत्वे उक्ते किञ्चित् किं कल्पनीयम्? अत्यन्तबाधः नास्ति इति कृत्वा तत्र किं वा कल्पनीयम् इति कृत्वा अस्माभिः तत्र व्यावहारिकत्वं कल्प्यते। प्रथमतः तयोः तात्विकत्वमेव वर्तते, विरोधः तस्य प्राबल्यं सिद्ध्यति इति कृत्वा तेन अन्योन्याश्रयः न भवति। तत्र प्रत्यक्ष अनुमानयोः तात्विकत्वं वर्तते इत्युक्तं। प्रत्यक्षस्य तात्विकत्वं केचन उभयमपि पारमार्थिकम् इति मन्यन्ते। तथा प्रत्यक्षमपि तात्विकसत्त्वं गृह्णाति, आगमोऽपि तात्विकं मिथ्यात्वं वदति इति। तर्हि को दोषः? तदानीं विरोधः जातः। एकस्मिन् वास्तवमिथ्यात्वं वास्तवसत्त्वं च न युज्यते। तदानीम् अपच्छेदन्यायः प्रवर्तते। परेण आगमेन प्रत्यक्षस्य बाधः कदा भवति? विरोधे। विरोधः कदा भवति? उभयस्यापि पारमार्थिकम्। एवञ्च तदानीम् अपच्छेदन्यायेन आगमेन प्रत्यक्षस्य बाधः सम्पन्नः। तदानीम् अपच्छेदन्यायप्रवृत्त्यर्थम् अस्य सर्वथा बाधः अयुज्यते इति कृत्वा व्यावहारिकसत्त्वं प्रत्यक्षविषयस्य अङ्गीकारः। इदानीम् अन्योन्याश्रयः नास्ति। तत्र पृच्छामः, तत्र प्रत्यक्षं व्यावहारिकसत्त्वं गृह्णाति इत्युक्तम्। अस्य कः अभिप्रायः? प्रत्यक्षं बाध्यार्थग्राहि वा अबाध्यार्थग्राहि वा इति। यदि बाध्यार्थग्राहि इत्युच्यते एतत्तु दोषान्तरं भवति। अन्योन्याश्रयः अस्ति न साधनीयं भवति।
दोषान्तरं समीचीनम् अन्योन्याश्रयः अस्ति न एतावत्पर्यन्तं जातम् अपच्छेदन्यायसिद्ध्यर्थं प्रत्यक्षस्य व्यावहारिकसत्त्वग्राहित्वं गृह्यते अङ्गीक्रियते तेन व्यावहारिकसत्त्वग्राहित्वम् अङ्गीक्रियते तेन अपच्छेदन्यायस्य अवसरो जातः तेन आगमस्य बाधकत्वं सिद्धम् एवञ्च आगमस्य बाधकत्वे सिद्धे अपच्छेदन बाधकत्वं कदा सिद्ध्यति अपच्छेदन्याये सिद्धे एवञ्च अपच्छेदन्याये सिद्धे आगमस्य बाधकत्वसिद्धौ आगमस्य बाधकत्वसिद्धौ बाधकत्व उपपादनार्थम् अपच्छेदन्याय साम्यसम्पादनार्थं विषयस्य व्यावहारिकत्वसिद्धौ अपच्छेदन्यायसिद्धौ अपच्छेदन्यायसिद्धौ आगमस्य बाधकत्वसिद्धौ आगमस्य बाधकत्वसिद्धौ विषयस्य निर्दोषत्वेन प्रत्यक्षविरुद्धम् आगमः निर्दोषोऽपि नैव प्रतिपादयितुं शक्यते निर्दोषत्वम् अन्यथा उपपद्यते अस्माभिः अर्थान्तरः तत्त्वमसि इति वाक्यस्य भगवद्गीते लक्षणार्थी किमर्थं निर्दोषात् निर्दोषत्वात् विष्टयोरेव इत्युच्यते समीचीनं तदुपरि वक्तव्यमस्ति अत्र व्यावहारिकसत्त्वग्राही इत्यस्य कः अभिप्रायः प्रत्यक्षं बाध्यार्थग्राही उत अबाध्यार्थग्राही यदि प्रत्यक्षम् आगमात् अबाधितम् अर्थं गृह्णाति तदा प्रत्यक्षस्य बाधः कथं वक्तुं शक्यते आगमेन प्रत्यक्षस्य कथं बाधः कुतः अबाध्यार्थग्राहित्वात् आगमेन प्रत्यक्षस्य बाधः नास्ति यदि च बाध्यार्थग्राही इति वदामः तदा प्रत्यक्षस्य अवकाशो वा नास्ति अबाध्यार्थग्राही नाम बाध्यत्वं त्रैकालिकनिषेधप्रतियोगित्वम् इति तथा च त्रैकालिकनिषेधप्रतियोगित्वं बाध्यत्वं चेत् तर्हि प्रत्यक्षस्य अवकाशो कुतो नास्ति अप्रामाण्यं जातम् अप्रामाण्यं जातं न तात्विकार्थग्राहित्वस्यैव प्रमाणतया प्रकृते प्रत्यक्षं बाध्यार्थग्राहि नाम त्रैकालिकनिषेधप्रतियोगी यः अर्थः तदर्थं गृह्णाति चेत् तर्हि प्रत्यक्षस्य प्रामाण्यमेव नास्ति इत्युक्तं स्यात् इति अपरः दोषः तत्र पुनः तदुपरि कोऽपि आक्षेपः अस्ति सः कोऽपि तत्रापि प्रश्नः प्रत्यक्षस्य व्यावहारिकसत्त्वग्राहित्वांशे बाधः नास्ति नाम आगमः न बाध्यते इत्युक्तं परन्तु तत्र आगमजन्य चरमवृत्तिः अस्ति चरमवृत्त्या अस्माभिः बाध्यते एव यदि चरमवृत्त्यापि प्रत्यक्ष विषय नाम प्रत्यक्षं तावत् न बाध्यते चेत् तर्हि प्रत्यक्षस्य पारमार्थग्राहित्वमेव अस्ति इत्युक्तं स्यात् अबाध्यार्थग्राहित्वात् तत्र नाम आगमपि न बाध्यते एवं चरमवृत्त्यापि न बाधः अस्ति इति चेत् त्रैकालिक अबाधितः पारमार्थिकत्वं प्राप्तम् अतः व्यावहारिकसत्त्वग्राही प्रत्यक्षस्यापि पारमार्थिकत्वग्राहित्वमेव स्यात् अतः तस्य सावकाशत्वं वा कथम् अस्ति नाम बाध्यत्वं कथं वक्तुं शक्यते इति चरमवृत्त्या बाध्यते इत्यपि बाध्यर्थविषयग्राह्यत्वात् अवकाशमेव नास्ति अप्रामाण्यत्वात् अप्रामाण्यात् अवकाशोऽपि नास्ति तदुत्तमेव अधिकं किमर्थम् आध्यात्मग्राहित्वेन प्रत्यक्षस्य सर्वथा अनवकाशः बाध्यत्वं नाम त्रिकालनिषेधप्रतियोगित्वं तथा च सर्वथा अप्रामाण्यं प्राप्तं बाध्यत्वं नाम तदेव तेषां बाध्यत्वं तदेव जगति सदसद्विलक्षणम् अनिर्वचनीयम् इति किमपि वर्तते एवम् उक्तमस्ति तेन आध्यत्वं त्रिकालनिषेधप्रतियोगित्वं
तादृशमर्थं चेत् प्रत्यक्षं गृह्णाति तर्हि प्रामाण्यं भद्रं तच्च प्रत्यक्षस्य अवकाशः एव नास्ति अवच्छेदन्यायस्य कृतं भवति अतः व्यावहारिकसत्त्वग्राहित्वेन इति शब्दमात्रं व्यावहारिकसत्त्वग्राहित्वेन नाम किम् अविद्यमानविषयकत्वेन अप्रामाण्यम् इत्येव अर्थः अङ्गीक्रियते वा अद्वैतवादिनः एतत् अङ्गीक्रियते वेदवाक्यानि शशविषाणतुल्यम् अर्थं गृह्णन्ति इति वदन्ति वा अद्वैतवादिनः प्रपञ्चं किं वदन्ति शशविषाणम् इति वदन्ति वा असद्विलक्षणम् इति वदन्ति नैव मिथ्या मिथ्यात्वं सत्यं परन्तु प्रतिपन्नोपादौ त्रैकालिकनिषेधप्रतियोगित्वम् एतत् असत्यं नैव शशविषाणस्य प्रतिपन्नोपादिरस्य वा प्रतिपन्नोपादौ त्रैकालिकनिषेधप्रतियोगित्वम् असत्ये पर्यवस्यते एवञ्च व्यावहारिकसत्यं नाम असत्यं नैव असतो वैलक्षण्यमस्ति निषेधप्रतियोगित्वम् असति प्रातिभाषिके व्यावहारिके च तुल्यं प्रतिपन्नोपादौ निषेधप्रतियोगित्वं व्यावहारिकस्यैव न तु असत्यं सर्वथा असत्यं नैव प्रतिपाद्यते अवकाशः अस्ति एव मया एव पञ्चरात्रं तदा उपयोज्यते अयं विषयविषाणि तदा तु तत्र येन शाब्दवस्तु भवति तत्र तस्यापि आरोपः क्रियते अस्य विशेषणस्यापि आरोपः क्रियते आरोपः क्रियते चेत् प्रातिभाषिकः जातः ततो असत्यम् आरोप्यमानम् असन्न भवति प्रातिभाषिकम् असत्येन न प्रतीयते खलु तत्र गोविषाणमस्ति शशविषाणम् इत्युच्यते शुक्तिरस्ति रजतमिदम् इत्युच्यते रजतं किम् असतु भवन्मते तेषां मते किञ्चित् एतेषां पक्षे सहायार्थं तेषां पक्षे सहायार्थं किञ्चित् भविष्यति इदानीम् अग्रे गच्छेत् एतेषां पक्षे एतेषां पक्षे इदानीं साहाय्यम् आचरितम् इदानीं तु तेषां पक्षे इदानीं फलितः फलितम् एवं सरसद्विलक्षणं गृह्णाति सरसद्विलक्षणं च मिथ्या असद्व्यतिरिक्तम् असद्व्यतिरिक्तं यतः तत्र प्रतिपन्नोपाधिरस्ति प्रतिपन्नो यत्र सरसद्विलक्षणं मिथ्या गीयते तत्र तु प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं परन्तु असत्त्वं नाम किं तत्र प्रतिपन्नोपाधिर्नास्ति परन्तु एतैः प्रत्यक्षं यद् गृह्णाति तत्र प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वम् उच्यते यत्र असत्त्वम् उच्यते तत्र तु प्रतिपन्नोपाधिर्नास्ति ततः व्यत्यासः अवच प्रत्यक्षं निरवकाशं चेत् अपच्छेदन्यायः नैव भवति सर्वथा प्रामाण्यं नास्ति इदानीं प्रामाण्यमस्ति व्यावहारिकसत्यं गृह्णाति व्यावहारिकसत्यमेव नास्ति असदैव तत् इति भवद्भिः प्रतिपाद्यते सदैव नैव त्रैकालिकनिषेधप्रतियोगित्वम् इति गृहीत्वा भवद्भिः असत्यमापादयति नहि त्रैकालिकनिषेधप्रतियोगित्वं मिथ्यात्वं नाम किं व्यावहारिकत्वं नाम प्रतिपन्नोपादौ तथा च घटपटादिकम् अस्ति न सर्वथा त्रैकालिकनिषेधप्रतियोगी नैव किन्तु प्रतिपन्नोपादौ त्रैकालिकनिषेधः असत्त्वं नैव आपादयति सरसद्विलक्षणमेव न सिद्धं प्रथमतः सरसद्विलक्षणम् इति न सिद्धं नाम एकस्मिन्नेव धर्मेणे सत्तासत्त्वे कथं वा भवितुमर्हति सत्त्वासत्त्वेनैव उच्यते नाम तत् सत्तासत्त्वे एकधर्मनिष्ठप्रतियोगी इत्येव न सिद्धं नाम सरसद्विलक्षणम् इदानीम् उच्यते अतः तत्र प्रामाण्यमस्ति न असदेव इति उच्यते भवति तत्र तावत् सरसद्विलक्षणं कथं वा सिद्धम् इति प्रश्नः
ते पृच्छन्ति स्ववैलक्षण्यं स्मृतं किल? कथं स्यात्? अचापत्यासिद्धनीयते अस्माभिः उक्तं सच्चेन्न वाच्येत असच्चेन्न प्रतीयेत इति सदद्विलक्षण्यं वस्तुसिद्धम् इति अस्माभिः कथं नाम तादृशप्रतीत्या सच्चेन् न बाध्येत असच्चेन् न प्रतीयेत इत्यनयोः नाम असत्येन न प्रतीयेत इति अर्थीकरणे असत्येत न प्रतीयेत इत्यत्र विचारः तत्र प्रतीतिः उक्ता खलु तत्र तावत् अनया कथं वा सिद्ध सरसद्विलक्षण्यमिति किञ्चित् निरूप्यते वा सच्चेत् न बाध्येत परन्तु इदानीं जगद्बाध्यते जगद्बाध्यते च तस्मात् सन्न असच्चेन्न प्रतीयेत शिशविषाणवत् प्रतीयते च जगत् इति कृत्वा सत्त्वमपि नास्ति असत्त्वमपि नास्ति अतः वैलक्षण्यमस्ति खलु अतः सिद्धमेव तद् असत्येन न बाध्येत इत्यस्य असत्येन न प्रतीयेत नाम यद् असत् तन् न भाति इति अभिप्रायो वा तर्हि असतः शशविषाणस्य भानमस्ति शब्दाभासादिना शशविषाणम् इति शब्दः श्रूयते यदि तत् तस्य आरोपः क्रियते तर्हि तस्य प्रातिभासिकत्वं तदेव असत्त्वं नास्ति यदा आरोपः क्रियते आरोपकृत्वा तस्य प्रातिभासिकत्वं न असत्त्वं शशविषाणस्य आरोपः नास्ति शशविषाणं नास्ति शशविषाणं नास्ति इत्युक्तं तेन शशविषाणं नास्ति इत्युक्तौ तत्र निषेधार्थं तत्र प्रतियोगिज्ञानं तु अपेक्षितं तदा कथं भवति शशविषाणज्ञानं तु भवत्येव तत्र तस्य तु आरोपः एव कर्तव्यः मिथ्यात्वात् तस्य आरोपः एव यदि आरोपः क्रियते तर्हि प्रातिभासिकत्वं शशविषाणमस्ति इति शब्दाभासेन असतः शशविषाणस्य प्रतीतिर्भवति असच्चेन्न प्रतीयेत इति कथम् इति पृष्टं तदानीं भवता उक्तं शशविषाणमस्ति इति वाक्याभासेन किं प्रतीयते प्रतीयते इत्युक्तं प्रातिभासिकशशविषाणं प्रतीयते इत्युक्तं तेन अतः अतः असत् न प्रतीयते इत्यस्य नैव दोषः शब्दाभासादिनः असच्छशविषाणं नैव अस्य उत्तरमस्ति न्यायान्ते परन्तु शशविषाणम् अस्ति किम् आरोप्यते असत्त्वं नाम किं शशविषाणम् अस्ति अत्र अधिष्ठानं किम् आरोप्यं किम् तेषां वाक्यमेव दत्तम् इदं रजतं किम् आरोप्यं किम् अधिष्ठानं तत्र शुक्तिः अधिष्ठानं तत्र रजतम् आरोप्यते शशविषाणम् अस्ति तद्वदिदं तर्हि पारिभाषिकं किम् प्रातिभासिकं सत्यं भवति न तु शशविषाणं तथा भवति वा यथा भवति वा शशविषाणम् अरे किमर्थं वक्तुं न शक्यते सत्त्वमारोप्यते तत्र अधिष्ठानं भवति शशविषाणं शशविषाणम् असत् शशविषाणम् असत् इति वाक्ये शशविषाणम् अधीत्य सत्त्वम् आरोप्यते तदा च प्रतीतिः आगते तत्र आरोपः कर्तुं शक्यते मिथ्यावस्थे मिथ्यावस्थाने आरोपः कर्तुं शक्यते मिथ्यावस्थे नैव आरोप्यते असति सत्त्वमारोप्यते असतः पुनः मिथ्यात्ववैलक्षण्यं नास्ति असतः मिथ्यात्ववैलक्षण्यं नास्ति अद्वैतसिद्धान्ते भवान् अद्वैते अस्ति किल इदानीम् भवतः चिन्तानाम् एवम् मैक् स्वीकरोतु अयं भावः अस्ति यस्य जयरामः एवं वदति शशविषाणम् अस्ति इत्यनेन शशविषाणम् अधिष्ठानं कृत्वा अस्तित्वम् आरोप्यते ततः शशविषाणस्य मिथ्यात्वम् असत्त्वं न सिद्ध्यति अस्तित्वस्य आरोप्यस्य मिथ्यात्वं सिद्ध्यति इति उच्यते अस्माभिः तेन उच्यते अधिष्ठानं ज्ञातं स्यात् सद्भ्यां सर्वस्य ज्ञाने अधिष्ठानं ज्ञातः आरोपः तदा एव भवति अधिष्ठानज्ञाने इत्थञ्च शशविषाणस्य ज्ञानम् अपेक्षितं
शशविषाणस्य ज्ञानं कथं भवति? शशविषाणमस्ति इति वा कथमपि शब्दाभासेन भवेत्। शब्दाभासेन भवति चेत् आरोपितमेव तत्। इत्थञ्च तत् न असत् भवितुमर्हति। इत्थञ्च ज्ञातम् अधिष्ठानम् असत् न भवितुमर्हति। अतः तत् सत् इत्युक्ते सत्त्वं तत्र आरोप्यते अधिष्ठाने। भवतु नाम आरोपितं सत्त्वं भवतु, परन्तु तत् सत्विलक्षणम् इति भवतः अभिप्रायः। एवं वा? कुतो तत्र सत्त्वम् आरोपितुं शक्यते, कुतो न असत् भवितुमर्हति पृच्छति। शशविषाणम् असत् कुतो न भवितुमर्हति? हा? प्रसिद्धा प्रतीतत्वात् यत् प्रतीयते तत् असत् इति व्याप्तिः इदानीं साधनीया भवति। असत् प्रतीयते इति अस्माकं वादः, न प्रतीयते इति भवतः वादः। शब्दाभासेन प्रतीयते इति तेषां वादः, तत् खण्डनीयम्। अत्र अशस्यविषयाणं प्रतीयते, सत्त्वम् आरोप्यते। आरोपितं सत्त्वं प्रातिभासिकं स्यान्नाम शशविषाणं तु असदेव, अतः असत् प्रतीयते। असच्चेन् न प्रतीयेत इति व्याप्तिः भग्ना। नैव यत् आरोप्यते आरोप्यतया प्रतीति तत् प्रातिभासिकम्। यदि तस्य प्रतीतिः आरोपितो न शून्यं नास्ति इत्युच्यते। तत्रापि आरोपः। अरे बौद्धवादः निराक्रियते। बौद्धैः शून्यं तत्त्वमित्युक्तं, शून्यं नास्ति इति भवतः उच्यते। परमतसिद्धमेव अस्माकं चेत् तद् असति, शून्यम् असति। ततः असत्येन अपरोक्षतया न परोक्षतः प्रतीयताम्, अपरोक्षतो न प्रतीयते। तर्हि व्याप्तिः यदि यत् अपरोक्षतया प्रतीयते, यत् अपरोक्षतया प्रतीयते तत् असन्न भवति। यत् असत् तत् अपरोक्षतया न प्रतीयते। जगत् अपरोक्षतया प्रतीयते तत् असत् भवितुं नार्हति। एवञ्च सदसद्वैलक्षण्यरूपं मिथ्यात्वं जगतः अस्ति, न असत्त्वं। तादृशव्यावहारिकसत्त्वम् अवलम्ब्य प्रत्यक्षं प्रवर्तते। प्रत्यक्षस्य अनवकाशः सर्वथा अनवकाशः इति न भवति इति भवताम् उपरि इदानीं वदति। वज्राघातः इति अस्ति। प्रत्यक्षस्य अवकाशो अस्ति, प्रत्यक्षं न सर्वथा निरवकाशम्। मिथ्या घटपटादिकम् अवलम्ब्य प्रत्यक्षस्य व्यावहारिकप्रामाण्यं रक्षितम्। असदपि अपरोक्षतया प्रतीयते इति समर्थयन्तु अस्ति किल रजते भासते। अपि च प्रतिबन्धवादपूरणमात्रेण असत्त्वव्यतिरेकः न सिद्ध्यति इत्यभ्यस्य तदपि वक्तव्यं। सर्वत्र अन्यत्र असतः एव इत्यादि अस्ति वा तत्र प्रथमतः अपरोक्षतया यत् प्रतीयमानं न भवति तदसत् इत्युक्तं, परन्तु असतः अपि अपरोक्षप्रतीतिः अस्ति एव। कथम् इत्युक्ते इदं रजतम् इत्यत्र रजतं तावत् अत्यन्तम् असत्, असदेव रजतं प्रत्यभारति अस्माकं रीत्या उच्यते। अतः अत्यन्त असत् रजतं तत्र प्रतीयते एव, अपरोक्षतया प्रतीयते। प्रतीयते किल दोषवशात्वा भवतु गुणवशात्वा भवतु प्रतीयते इति तद्वादः न्यायकः अपरोक्षतया न प्रतीयेत, असत् चेत् अपरोक्षतया न प्रतीयेत, दोषवशात् वा भवतु किं वा भवतु, परन्तु अत्यन्त असत् रजतं तत्र अपरोक्षतया प्रतीयते खलु। केन उक्तम् अत्यन्त असत् इति? भवतः एषः भवतां मध्ये किं रजतं? यतः असत् न प्रतीयते अत एव रजतं नैव असत्। प्रातिभासिकं नाम अस्ति वा न वा रजतं? प्रातिभासिकमस्ति इति कोर्तः। तर्हि तत्र प्रातिभासिकं प्रातिभासकत्वेन प्रतीयते वा अप्रातिभासिकत्वेन प्रतीयते? आविद्यकं रजतम्, अविद्याकार्यभूतं रजतं किञ्चिदस्ति तत् प्रतीयते। अपरोक्षज्ञानं भवति चेत् वस्तु स्यादेव।
मायिकं वास्य प्रातिभासिकं अविद्याकारकं तर्हि अत्र आविद्यकं मायिकम् इति वस्तुतः अङ्गीक्रियते वा भवद्भिः? जगत् मायिकं एकम् आविद्यकम् एकम् तत्र मायिकम् इत्यपि अस्ति। मायिकं जगत् तत्र मायिकम् आविद्यकम् इति अङ्गीक्रियते वा? नाम मायिकत्वं नाम किम्, आविद्यकत्वं नाम किम्? माया निर्मितं ब्रह्मज्ञानपर्यन्तं तिष्ठति अविद्यानिर्मितम् अविद्यानिवृत्तौ नश्यति तदेव प्रातिभासिकव्यावहारिकं तथा वक्तुं न शक्यते, यतः भवद्भिरेव ऐन्द्रजालिकादीनां मायिकत्वं वर्तते इत्यङ्गीक्रियते। ऐन्द्रजालिकं तावत् प्रातिभासिकं, तर्हि ब्रह्मज्ञानेतर बाधितमस्ति वा तत्र? मायिकत्वं नाम किमित्युक्तम्? नाम ऐन्द्रजालिकादीनां मायिकत्वे अत्र माया नाम ऐन्द्रजालिकस्य शक्तिविशेषः अत्र माया नाम जगत् मायिकं तत्र माया नाम अज्ञानस्य नाम किमित्युक्तम्? अज्ञानेन सृष्टम् इत्येव उक्तं भवति खलु? नाम अज्ञानेन नाम अज्ञानस्य शक्तिद्वयम् अविद्यात्वं मायात्वं मायाशक्त्या निर्मितं परैर्दृश्यते मायिकस्य न दृश्यते अविद्यया निर्मितं सृष्टस्यापि दृश्यते अन्येषामपि दृश्यते शक्तिद्वयं मायिका आविद्यतयोः प्रातिभासिकं तद् तत्रापि असद्भासते इति द्वय उपवादः तत्त्वद्वयं प्रातिभासिकं भासते तत् प्रातिभासिकत्वेन भाति वा अप्रातिभासिकत्वेन भाति वा इति प्रश्नः। प्रातिभासिकत्वेन भासते चेत् प्रातिभासिकत्वेन भासते चेत् प्रातिभासिकत्वं प्रवृत्तिजनकमेव न स्यात्। कुतः इत्युक्ते तत्र प्रतीतिवादशरीरत्वं प्रातिभासिकत्वं नाम तत्र अर्थक्रियाकारित्वं नास्ति, अतः प्रवृत्तिरपि न स्यात्। अतः यदि प्रातिभासिकत्वं प्रातिभासिकत्वेन भाति प्रातिभासिकं प्रातिभासिकत्वेन भाति तर्हि प्रवृत्तिरेव न स्यात्। तथा च अप्रातिभासिकत्वेन यदा भाति तर्हि प्रातिभासिकम् अप्रातिभासिकत्वेन भागमिति कृत्वा प्रातिभासिकं न स्यात्, नाम असत् नाम असत् स्यादित्येव अर्थः। प्रातिभासिके अप्रातिभासिकत्वं नाम नास्त्येव असत् असत् तर्हि असत् भासते प्रातिभासिके प्रातिभासिकम् अप्रातिभासिकत्वेन भाति चेत् प्रातिभासिके अप्रातिभासिकत्वम् असत् इति कृत्वा असत्यरूपेणैव भानं स्यात्। असतः अपरोक्षप्रवृत्तिः अतः तत्र असत्यमेव नाम अपरोक्षतः न प्रतीयते नियमः। प्रातिभासिके आरोपितं यद् अप्रातिभासिकं तदपि प्रातिभासिके अप्रातिभासिकत्वं तत्र प्रातिभासिकम् इति उच्यते। प्रातिभासिके अप्रातिभासिकत्वम् आरोप्यते वा? प्रातिभासिकं प्रजनं तत् अप्रातिभासिकत्वेन भासते प्रवृत्तिरूपवत् एतद् अप्रातिभासिकत्वं न असत् अप्रातिभासिकत्वमपि भासते यत् कारणतः तदपि प्रातिभासिकं यतः सा भ्रान्तिः किल प्रातिभासिके अप्रातिभासिकत्व प्रतीतिः भ्रान्तिः। प्रातिभासिकत्वं नाम किम् इति तत्रापि प्रातिभासिकत्वं नाम किम् इति प्रश्नः। अप्रातिभासिकत्वं व्यावहारिकत्वं नाम धर्मः प्रातिभासिके रजते भासमानः धर्मः प्रातिभासिकः तत्रैव अप्रातिभासिके यावत् प्रातिभासिकत्वं भाति प्रातिभासिके रजते यत् अप्रातिभासिकत्वं भाति तद् अप्रातिभासिकत्वं नाम किम्? अप्रातिभासिकत्वं प्रातिभासिकत्वेन भाति वा अप्रातिभासिकत्वेन भाति वा? प्रातिभासिकत्वं प्रातिभासिकत्वेन भाति वा अप्रातिभासिकत्वेन भाति वा? प्रातिभासिकत्वेन भाति चेत् तत्र प्रातिभासिकत्वं प्रातिभासिकं स्यात्
प्रवृत्तिः न स्यात् प्रवृत्तिः न स्यात् ये प्रवृत्तिः न स्यात् यदि प्रातिभासिकत्वम् अप्रातिभासिकत्वेन प्रतिभाति अप्रातिभासिकत्वेन प्रतिभाति तदा तद् असमित्येव स्यात् प्रातिभासिकत्वेन भाति एतत् प्रातिभासिकत्वम् असत्वा अथवा प्रातिभासिकम् इति प्रश्नः। यदि असत् तर्हि प्रवृत्तिर्न स्यात्। यदि प्रातिभासिकत्वं पुनः प्रातिभासिकं तर्हि तत् पुनः कथं भासते? एतदेव रुद्रादिश्रीपादैः तत्रापि प्रथमतः वैषम्यमुक्तम् उपजीव्य उपजीवकभाव वैषम्यं वर्तते। किं सम्पन्नम् इदानीं तथा च वैषम्यं वर्तते एव इति कृत्वा अन्योन्याश्रयसत्त्वात् ಅದು ಬಿಡು ಇವಾಗ ಎರಡನೇ ಪಕ್ಷಕ್ಕೆ ಬನ್ನಿ अवकाशः नास्ति एव इति प्रत्यक्षः अप्रामाण्यम् अप्रामाण्यात् अನ್ಬೇಡ व्यावहारिक व्यावहारिकं निर्वक्तुं न शक्यते इति कृत्वा व्यावहारिकग्राह्यत्वं नास्ति अतः तत्र अवकाशः नास्ति प्रत्यक्षस्य इति सिद्धमिति कृत्वा तत्र वैषम्यं नास्ति वैषम्यं वर्तते अतः नाम अपच्छेदन्यायानुसारेण प्रातिभासिकभावः भवितुं न शक्यते इति तत्रापि पुनः प्रश्नः उपजीव उपजीवकभाव वैषम्यं तावत् प्रथमतः उक्तम् अस्माभिः प्रत्यक्षम् उपजीव्यम् आगमस्तावत् उपजीवकः इति तत्र भवद्भिः उत्तरं न दत्तं तत्र वैषम्यं वर्तते एव खलु परन्तु उपजीव्यत्वं कथम् आगमस्य प्रत्यक्ष उपजीव्यत्वं प्रत्यक्षम् उपजीव्य आगम प्रवर्तते येह नानास्तिकिञ्चनः इति मिथ्यात्ववाचकः आगमः तत् प्रत्यक्षम् अवलम्ब्य प्रवर्तते इति समर्थ्यते तत्र इह नाना नास्ति इति तत्र उच्यते आगमे उच्यते कथं वदति इति वदतु तत्र धर्मग्राहिकांशे एव तत्र उपजीव प्रतियोगिग्राहिकांशे कुतः इह नाना नास्ति इति निषिद्धते इति कृत्वा तत्र प्रतियोगिकः नाना नाना नाम किं विघ्नपटादिप्रपञ्च एवञ्च प्रतियोगिनं ज्ञात्वा प्रत्यक्षे प्रतियोगिनं प्रत्यक्षेण ज्ञात्वा तत्र आगमे तद् नाम आगमेन निषेधः क्रियते तर्हि प्रतियोगिग्राहकांशे प्रत्यक्षस्य उपजीवत्वं वर्तते अतः उपजीवस्य प्राबल्यात् कथम् आगमेन प्रत्यक्षस्य बाध्यत्वम् उपजीव्यत्वा प्राबल्यमुक्तं तदुपरि उपजीवत्वेन प्राबल्यं तस्य तेन कः पुरुषः इदं वेदमिति ज्ञानं भवति उच्यते अग्रे वेदमिति ज्ञानं भवति समर्पयते पुरस्यैव इदानीं उपजीव्यत्वम् तद्भावत् प्रबलं तु न भवति परन्तु उपजीव्यत्वमस्ति तत् कथम् अनुज्यते इदं रजतम् इत्यत्र इदं रजतम् इति उपजीव्यज्ञानं उपजीव्यं तत्र रजतं गृह्णाति तत्र तदनन्तरं नेदं रजतम् इत्यत्र रजतं नास्ति इति निषिध्यते अतः उपजीवकं नेदं रजतम् इति ज्ञानम् उपजीव्यम् इदं रजतम् इति ज्ञानं बाधते एव उपजीव्यमस्ति प्रतियोगी ग्राहकतया उपजीव्यमस्ति प्रतियोगी ग्राहकतया परन्तु प्रबलं न भवति किन्तु बाधते एव इति उपजीवकम् उपजीव्यं बाधते इत्युक्तम् नाम उपजीव्यं केवलम् उपजीव्यं प्राबल्यम् इति नोचते परन्तु परीक्षित उपजीव्यं प्राबल्यं भवति प्रबलं भवति परीक्षितम् उपजीव्यं नाम इदं रजतमिति ज्ञानं परीक्षित उपजीव्यं न
अपरीक्षितम् अपरीक्षितं तत् अयं घटः अयं घटः इत्यादिकं तु परीक्षितं भवति तत्र गत्वा घटादि गृहीत्वा जलं पीत्वा तत् सर्वं क्रियते इति कृत्वा तत् तादृश उपजीव्यं परीक्षितं भवति इति कृत्वा परीक्षितम् उपजीव्यमेव उपजीवकं भासते प्रकृते इदं रजतमिति ज्ञानम् अपरीक्षितमिति कृत्वा तस्य न बाधते घटपटादि प्रत्यक्षं तु तत् परीक्षितम् इति कृत्वा तस्यैव प्राबल्यं वर्तते तादृश उपजीवकं बाधते एव परीक्षितत्वं भवति वा नास्ति किल अद्वैतिनां मते तस्यापि बाधकमस्ति किं कृतं परीक्षा का कृता प्रवृत्तिः जलानयनं तर्हि तस्य परीक्षितत्वम् अङ्गीक्रियन्ते परीक्षया किं सिद्ध्यति परीक्षया किं सिद्ध्यति व्यावहारिकत्वं सिद्ध्यति बालमात्रं व्यावहारिकं बाध्यते एव ज्ञातम् अनुज्ञता नाम सार्वपरीक्षा घटपटादि प्रत्यक्षे या परीक्षा जलाहरणादि परीक्षा सा नाम न बाध्यते इति न किन्तु बाध्यते एव इति नाम जलाहरणमपि बाध्यते ब्रह्मज्ञाने जलाहरणादिकमपि बाध्यते एव ब्रह्मज्ञानेन इति व्यावहारिकत्वमेव सिद्ध्यति न पुनः पारमार्थिकत्वम् इति तदा च परीक्षितम् इदम् इति किमपि शिण्डं न भवति परीक्षापि बाध्यते केन बाध्यते ब्रह्मज्ञानेन ब्रह्मज्ञानं केन नाम सः निर्णयः जातो वा इदानीं ब्रह्मज्ञाने नैव ब्रह्मज्ञाने नाम तत्र परीक्षा ब्रह्मज्ञानेन बाध्यते इत्युक्तं नाम परीक्षायाः ब्रह्मज्ञानेन सर्वेषां ब्रह्मज्ञानेन बाध्यत्वं वर्तते इति तत् केन सिद्धं केन प्रमाणेन ब्रह्मज्ञानं जातं वा अथवा ब्रह्मज्ञानं केन जायते रसप्रमाणे वर्तते वा नाम तस्य व्यावहारिकत्वं सिद्धमित्युक्तं तस्य व्यावहारिकत्वं केन प्रमाणेन सिद्धमिति इदानीं जलाहरणादिक्रिया अर्थक्रियाकारित्वं वर्तते अर्थक्रियाकारित्वं बाध्यते एव इत्युक्तं केन प्रमाणेन अर्थक्रियाकारित्वं बाध्यते केन बाध्यते इदानीम् इदं रजतम् इति ज्ञानं नेदं रजतम् इत्यनेन बाध्यते तत्र अर्थक्रियाकारकजलाहरणादिक्रियाणां तावत् बाध्यत्वं केन उच्यते जलपानं कृतं जलपानं कृतं ततः तृषानिवृत्तिः ततः तृप्तिः सुखं साक्षित नाम सुखं तावत् साक्षिसिद्धं साक्षे नाम साक्षिणः नाम साक्ष्यसिद्धत्वात् साक्षिणः तत्र बाध्यत्वं न शक्यते खलु यदि साक्षिणा गृहीतं तदपि बाध्यम् इत्युच्यते तर्हि बाध्यत्वं साक्षिणः अप्रामाण्यं स्यात् साक्षे ब्रह्म नाम साक्षिणः ब्रह्मस्वरूपत्वमङ्गी नाम ब्रह्मस्वरूपत्वम् अङ्गीक्रियते तर्हि तस्य अप्रामाण्यमिति उच्यते तर्हि ब्रह्मणात् अप्रामाण्यं स्यात् साध्यत्वम् अङ्गीक्रियते नाम साक्षिणा यद् गृहीतं तद् बाध्यते साक्षी तु न बाध्यते इदानीं अस्य उत्तरम् उत्तरे भवता साक्षिणा गृहीतम् अन्यत् साक्षी अन्यत् वा यदि साक्षी पारमार्थिक नाम सत्यः तत् गृहीतम् असत्यं कथं वा भवितुमर्हति ಪ್ರಾಮಾಣಿಕ ಸುಳ್ಳು ಹೇಳಲ್ವಾ ಹಾಗೆ ಒಳ್ಳೆ ಮನುಷ್ಯ ನಾನು ಸುಳ್ಳು ಹೇಳಲ್ವಾ ಇಲ್ಲಿಗೆ ಬರ್ಲಿಕ್ಕೆ ಉದಾಸೀನ ಆದರೆ ನಂಗೆ ಸ್ವಲ್ಪ ಹೊಟ್ಟೆ ನೋವಿದೆಯಪ್ಪ परन्तु सुदृढो निर्णयो यत्र वेद्यं तत् साक्षिदर्शनम् इत्यस्ति खलु दर्शनमिति तैरपि अङ्गीक्रियते साक्षिदर्शनमपि ब्रह्मज्ञानेन बाध्यते तेषां मते रजतं गृह्णाति साक्षी रजतं केन गृह्यते साक्षिणा चक्षुषा नैव इदं रजतमिति केन गृह्यते साक्षिणा एवञ्च रजतग्राही भवति साक्षी रजतं प्रामाणिकं वा अप्रामाणिकं साक्षी
साक्षिणा उक्तमपि नैव चेतुं शक्यं तत्र विश्वासः संशयः स्यादत्र अप्रामाणिकं वाच्यमेव यद्गृह्यते इदानीं संशयः नास्ति भो। अन्ते बाध्यते किल इदानीं प्रवृत्तिर्भवति आचार्यैः उक्तं मध्ये तत्र संशयः अपि अप्रामाणिकमिति क्रियते तर्हि सर्वत्रापि संशयस्य प्रवृत्तिरेव न स्यात् तद् द्वैतमध्ये भवतु नाम तेषामध्ये तेषामदेव उत्तरं प्रवृत्तिरेव न स्यात् साक्षिणः अपि बाध्यतां क्रियते प्रवृत्तिरेव न स्यात् तत्रापि यदि प्रामाण्यविषये न भवति तर्हि तत्र प्रामाण्यज्ञानमेव न भवति तत्र प्रवृत्तिरेव न स्यात् इदानीं तत्र रजतं दृष्टं किं रजतमेव इति भवान् प्रत्येति इदं रजतं भवत्येव इति जानाति वा नैव दूरे रजतं दूरे रजतं इदं रजतं इदं रजतं भवत्येव इति भवान् गच्छति वा तत्र धावति वा भवतु वा न वा कदाचित् पश्यामि गच्छति न वा किं निश्शङ्का प्रवृत्तिः सशङ्का प्रवृत्तिः परं तत्तु प्रामाणिकमिति स्यात् यदि तत् रजतं प्रामाणिकं स्यात् तर्हि सशङ्का प्रवृत्तिर्वा यदि तस्य प्रामाणिकत्वं स्यात् तर्हि ग्रहणं प्रवृत्तिः सशङ्का वा निशङ्का शङ्का एव सर्वत्र व्यावहारिकसत्त्वं तु निश्चितं पारमार्थिकत्वं तु सन्दिग्धमेव ईदृशेषु सशङ्का कालो तत्र शङ्का एव भवति कालो तत्र शङ्का एव भवति दुःखादौ शङ्का एव न भवति इत्यस्य कोऽर्थः सत्यं नैव व्यावहारिकं सिद्धसिद्धान्ते सुखविषये शङ्का नास्ति व्यावहारिकं सुखमस्ति परन्तु रजतविषये इदं व्यावहारिकं वा प्रातिभासिकं शङ्का एवञ्च साक्षिणः तादृशप्रामाण्यम् अङ्गीक्रियते व्यावहारिक नियतप्रामाण्यं नाम किं व्यावहारिकसत्त्वग्राहित्वं नियतं पारमार्थिकसत्त्वग्राहित्वं तत्रापि सत्त्वं दृश्यते साक्षिणः परन्तु बाध्यते इहैव बाध्यते नैव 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 तदेव उक्तं बाह्यविषये सत्त्वं गृह्णातु तत् व्यावहारिकमेव भवेत् इति न परन्तु सुखादिविषये सत्त्वं गृह्णातु तत् व्यावहारिकमेव ನೀವು ಪಾರಮಾರ್ಥಿಕಮೇವ ಅಂತ ಹೇಳ್ತೀರಿ ಅವರು ವ್ಯಾವಹಾರಿಕಮೇವ ಅಂತ ಹೇಳ್ತೀರಿ ಇದು ನಿಯತ ಪ್ರಾಮಾಣ್ಯ ಸಾಕ್ಷಿ ಮತ್ತು ಪಾರಮಾರ್ಥಿಕ ತತ್ವಗ್ರಾಹಿ सुदूरं गताः इदानीम् अपच्छेदन्यायः गतः तदधिकृत्य किञ्चित् भवद्भिः लघुचन्द्रिकानां दृष्टमिति श्रुतं तत्र किमपि अस्ति चेत् वदन्तु लघुचन्द्रिका द्रष्टुं नैव समयः आसीत् इदानीम् अहं भवतः किमपि वक्तव्यमस्ति तत्र नाम वैषम्यद्वयमेव निरूपितं पुनः प्रथमं वैषम्यं न उपजीवः विरोधः परीक्षितत्वविशिष्टम् उपजीव्यप्रबलमेव एवञ्च अत्र रजतांशे परीक्षितत्वं नास्ति परीक्षितत्वं प्रबलं न भवति परीक्षितत्वं नास्ति इत्यस्य कोऽर्थः प्रवृत्तिसमर्णः प्रवृत्तिजनकत्वं नाम प्रातिभाषिकं न इति निश्चयो नास्ति परन्तु घटपटादिविषये परीक्षा अस्ति किमिति गृह्णाति नाम अयं घटः अयं प्रातिभाषिको न इति गृह्णाति रजतवत् प्रातिभाषिको न इति गृह्णाति एवञ्च तेन बाधितं भवति बाधितो भवति प्रातिभाषिकं न इत्यस्य कोऽर्थः व्यावहारिकमिति नार्थः रजतवत् प्रातिभाषिकं न
सन्मति आसन् भवन्ति ते प्रातिपदिकं रजतवत् इदं न भवति इति गृह्णाति तथा च प्रबलं जातं प्रत्यक्षम् इति बाध्यते आगमः न पुनः आगमेन प्रत्यक्षस्य भावः तत्र सर्वथा अप्रामाण्यमेव वर्तते इति उक्तं नाम इदानीम् अपच्छेदन्याये तावत् प्रतिहर्त्रपच्छेदनिरूपकशास्त्रस्य नाम वाक्यस्य सर्वथा अप्रामाण्यं नास्ति इति तत्र उपादितं परन्तु प्रत्यक्ष आगमस्थले तावत् कथम् इति तत्परत्वात् परत्वाच्च निर्दोषत्वाच्च वैदिकं पूर्वस्य बाधकं न्यायं सर्प इत्याप्तवाक्यं वर्तते इति कारिका उक्ता अस्ति तत्र श्रुतेः प्राबल्यं कथं विशेषः तत्परत्वात् नाम नेन नास्ति किञ्चन इत्यस्य द्वितीयाभावे एव तात्पर्यमस्ति पुनः परत्वाच्च प्रथमतः प्रत्यक्षं प्रवर्तते तदनन्तरम् आगमः इति कृत्वा परत्वमपि अस्ति निर्दोषत्वाच्च अपौरुषेयत्वात् निर्दोषत्वमस्ति यथा अयं सर्पः इति वाक्यं भवति प्रथमः अयं सर्पः इति ज्ञानम् आप्तोक्तं वाक्यं तदनन्तरं नायं सर्पः इति उच्यते तदा तस्य तत्परत्वं नाम वाक्यस्य सर्पाभावे एव तात्पर्यमस्ति पुनः परत्वात् प्रथमतः अयं सर्पः इति ज्ञानं भवति तदनन्तरं नायं सर्पः इति अतः परत्वात् निर्दोषत्वाच्च आप्तेन उक्तत्वात् तस्य निर्दोषत्वमपि अस्ति कृत्वा यथा तत्र परेण पूर्वस्य बाधः एवम् अत्रापि आगमेन प्राबल्यं वर्तते इत्युक्तं प्रथमतः अयं सर्पः इति भ्रान्तिः तदनन्तरं नायं सर्पः इति ज्ञानेन तद् बाध्यते इत्युक्तं भवति नायं सर्पः इति ज्ञानं केन जातम् आप्तोक्तवाक्येन आप्तस्य निर्णयः कथं जातम् आप्तिनिश्चयः कथम् नायं सर्पः इति सः वदति चेत् तर्हि तत्र प्रत्यक्षम् आवश्यकं खलु नाम तस्यापि प्रत्यक्षम् आवश्यकम् अतः नायं सर्पः इति इति विद्यते यदि नायं सर्पः इति अहं वदामि तर्हि अविश्वासः स्यात् उत्तरादिश्रीचरणः वदति नायं सर्पः कल्याणः इयं रज्जुरस्ति तेषां प्रत्यक्ष आवश्यकता भवतु न समीचीनं तेषां प्रत्यक्ष अवकाशः भवतु न परन्तु यदि तैः एवम् उच्यते नायं सर्पः इति मया नेत्रं मिलित्वा अहं तत्र लोके न दृष्टं यतः तेषां प्रत्यक्षमस्ति अतः प्रतिदिनं दृश्यते आचार्यैः किं भवति भिन्नं विषये सः दृष्टान्तः अयं सर्पः निर्दोषत्वात् परन्तु श्रुतौ तु निर्दोषत्वस्य चिन्ता तु आप्तोक्तत्वेन नास्ति किल अवैदिकं नाम अपौरुषेयत्वात् तस्य आप्तोक्तं नास्ति इति कृत्वा तस्य प्रामाण्यं कथं निर्दोषत्वं कथं वा समर्थ्यते अत्र आप्तोक्तत्वेन उक्तं तत्र अपौरुषेयत्वात् निर्दोषत्वं नाम अत्र आप्तोक्तत्वेन प्रामाण्यं तत्र आप्तोक्तत्वेन निर्दोषत्वं अपौरुषेयत्वेन निर्दोषः तर्हि द्वैतश्रुतेन प्रामाण्यं स्यात् निर्दोषत्वेन अर्थान्तरं क्रियते तत्र आचरे तत्र किमस्ति इत्युक्ते तत्र द्वैतश्रुतीनां प्राबल्यात् केवलं पञ्चमहावाक्यानि स्वीकृत्यैव ते अद्वैतं समर्थयन्ति परन्तु तत्र अनेकाः श्रुतयः सन्ति द्वैतप्रतिपादकाः तर्हि नाम केवल नाम अत्र पञ्चमहावाक्ये नाम वाक्यार्थम् अत्र अनेकश्रुतीनां भागः वक्तुं शक्यते वा अत्र अनेके छात्राः सन्ति द्वौ मल्लौ आगच्छतः किं प्रतियोक्तुं सहकार भवन्ति अनेके पञ्चमहावाक्य इति बहुवादस्य अन्यायत्वात् अधिकसंख्याकत्वं न्यूनसंख्याकत्वं बहुवादस्य अन्यायत्वात् इति मीमांसान्यायसञ्चारः तस्य विचारः इति किञ्चित् वस्तूनि अनन्तरं विचारयति वयं एतावत्पर्यन्तं वाममार्गे गच्छामः मुख्या समस्या अस्ति अत्र
प्रायश्चित चित्तबोधक वाक्यानां प्रामाण्य अप्रामाण्य चिंता। तत्र प्रामाण्यं नाम किम्? अनुष्ठापकत्वम्। अप्रामाण्यं नाम किम्? अविद्यमानार्थबोधकत्वं नैव, अननुष्ठापकत्वम्। इदानीम् आरब्धस्य यागस्य द्वयं प्रसङ्गम्। अदक्षिणाकत्वेन कर्तव्यत्वम् अथवा सर्वस्वदक्षिणाकत्वेन कर्तव्यम्। यदि अदक्षिणाकत्वेन क्रियते तर्हि प्रतिहत्रपच्छेद प्रायश्चित्तवाक्यस्य अननुष्ठापकम्। यदि सर्वस्वदक्षिणाकत्वेन क्रियते तर्हि उद्गात्रपच्छेद प्रायश्चित्तबोधकस्य वाक्यस्य अननुष्ठापकम्। एतत् कथं रक्ष्यते? इदानीं भवद्भिः क्रियते परप्राबल्यात् प्रसक्तस्य कर्मणः अदक्षिणाकत्वेन समापनम्। इदानीं किं शास्त्रं वाचितम्? अननुष्ठापकं किं जातं? प्रतिहत्रपच्छेद प्रायश्चित्तबोधकवाक्यस्य अननुष्ठापकत्वं जातम्। अप्रामाण्यं। अस्मिन् यागे सर्वथा अनुष्ठापकत्वं नहि प्रतिहत्रपच्छेद निमित्तम् आरब्धः यागः अदक्षिणाकत्वेन नैव क्रियते। प्रतिहत्रपच्छेदक निमित्त बोधकशास्त्रस्य प्रथमप्रयोगे अननुष्ठापकत्वमेव। कथं? सर्वस्वदक्षिणायाः अहं वदामि। प्रतिहत्रपच्छेद निमित्तवाक्यं किं वदति? आरब्धं कर्म सर्वस्वजानेन समापनीयः इत्येव वदति। आरब्ध तद् अन्यत्र दीयते चेत् प्रायश्चित्तं नानुष्ठितम्। यत्र कुत्रापि सर्वस्वं दीयते चेत् किं प्रायश्चित्तम् अनुष्ठितम्? आरब्धः यागः सर्वस्वदक्षिणाकत्वेन समापनीयः इति वदति प्रतिहत्रपच्छेद निमित्त शास्त्रम्। प्रायश्चित्तशास्त्रम्। किं तदनुष्ठितम्? आरब्धयागे सर्वस्वदान पूर्वकं समापनम्। अंशे अंशे मास्तु शास्त्रस्य प्रामाण्यं सर्वस्वदक्षिणायाः प्रामाण्यं सम्पन्नम् इत्येव भवद्भिः उद्घोषः क्रियते। दक्षिणायाः प्रामाण्याप्रामाण्यशङ्का नैव, शास्त्रयोः प्रामाण्याप्रामाण्यशङ्का। इवञ्च उभयोः शास्त्रयोः प्रामाण्यं रक्षितं तम्। रक्षितं वा? तर्हि कथम् अपच्छेदन्यायः? तत्र शास्त्रयोः किम् अप्रामाण्यं नाम कीदृशं याथार्थ्यरूपम् अप्रामाण्यमस्ति? याथार्थ्यमस्ति। अत्र प्रतिबद्धता वाक्यानि बोधयन्ति एकैकावच्छेदे तदा कर्तुं शक्यते। परन्तु यत्र समस्या अस्ति उभयोः क्रमेण अवच्छेदः जातः तत्र समस्या। तत्र अन्यतरस्य शास्त्रस्य अप्रामाण्यं विना अत्र समाधानं कर्तुं किमस्ति? पूर्वयागे एव सर्वस्वदक्षिणा दीया इति अस्य वाक्यस्य नार्थः कोऽर्थः उच्यते। यदि प्रतिहत्तापच्छेद्याः सर्वविधं दद्यात् यत्र कुत्रापि दद्यात् किल? गङ्गायां गङ्गातीरे तत्र सर्वस्वदक्षिणा नाम यत्र निमित्तं तत्रैव निमित्तितकार्याणि तर्हि विरोधः एव नास्ति तयोः शास्त्रयोः। सर्वस्वदक्षिणा देया इति सत्यशास्त्रं वदति, अनन्तरं दीयते। अदक्षिणाकत्वेन समापनीया इति वदति, अदक्षिणाकत्वेन समापनीया। विरोधः एव नास्ति। विरोधः कदा प्रसज्यते? एकस्मिन्नेव यागे सर्वस्वदक्षिणाकत्वेन कर्तव्यत्वम् अदक्षिणाकत्वेन असाध्यम्। निमित्तान्तर असत्त्वे सति निमित्तान्तर असत्त्वे सति असति उद्गात्रपच्छेदे अन्यत् यत्किमपि निमित्तान्तरं यदि नास्ति चेत् अनेन शास्त्रेण एतादृशं निमित्तं जातं चेत् नैमित्तिकं भवेत् इति अस्य अर्थः। तदा तु अस्य शास्त्रस्य अनुष्ठापकत्वं तु अस्ति एव। किं तच्छास्त्रं तथा वदति? शास्त्रस्य तच्छास्त्रं वदति एतावदेव। तर्हि
प्रवर्तकत्वमेव न स्यात्। तर्हि विरोध एव नास्ति शास्त्रयोः। भवति विरोधः कदा भ्रान्तिदशायां विरोधः वास्तवमर्थमादाय चेत् वास्तवः विरोधः आवश्यकः, भ्रान्तः विरोधः नैव आवश्यकः। भ्रान्तिदशायां विरोधः प्रत्यक्ष आगमयोः अनेन नास्ति सङ्गतः, इच्छनयोः प्रत्यक्षः विरोधः, वास्तविकः विरोधः। तच्छमनार्थं प्रत्यक्षस्य वास्तविकः विरोधः कदापि उपशमः शङ्कादशायां वास्तवः विरोधः अस्ति, तत्परिहारार्थं सत्त्वं गौणम् इति एवमत्र वक्तव्यं। यदि प्रतिहत्रमच्छेदशास्त्रस्य प्रतिबन्धाभावे एतदनुष्ठानमित्यर्थः क्रियते तर्हि वास्तवविरोधः एव नास्ति। भ्रान्त्यागतविरोधः कुत्रापि शास्त्रे समग्रमीमांसायां कुत्रापि वास्तु स्वयं पुट्टिकायामेव वदति सः कुमारभट्टः, वस्तुतः विरोधः कुत्रापि नास्ति, भ्रान्त्या विरोधः आयाति। घटघटाभावयोः वस्तुतः विरोधः नास्ति, तत्र अस्ति। यदावनीय ज्योति आवनीय ज्योति इति अस्ति, पदे ज्योति इति अस्ति, तत्र किं वास्तवः विरोधः अस्ति? नैव। कथं वास्तवविरोधः? यदा पदे ज्योति इति शास्त्रं वयं न पश्यामः अथवा तत् विस्मृत्य उपविशामः, तदानीं यदावनीय ज्योति इति वाक्यस्य अस्माकं अयमर्थः वाक्यार्थयोर्विरोधो अस्ति न वा? आगमनीये जुहोति, पदे जुहोति, वास्तविकः विरोधः वाक्यार्थयोः अस्ति न? सिद्धान्तात् पदे विरोधे आगमनीय उतं न भवति, आगमनीये विरोधे पदे उतं न भवति। आपाततः विरोधस्तु भवत्येव, आपाततः विरोधस्तु भवत्येव। यदा तु एकः प्रश्नः, यदावनीये जुहोति पदे जुहोति इति भवद्भिः स्वीकृत्य अत्र दृष्टान्तत्वेन स्वीकृत्य अत्र उक्तं, परन्तु तत्र यदावनीये जुहोति इति सामान्यं, पदे जुहोति इति विशेषः। तत्र सामान्यविशेषभावं स्वीकृत्य प्रकृतेरर्थः वक्तुं शक्यते वा? प्रकृते मास्तु, पदाधिकरणत्वं नाम किं पदहोमस्य आहवनीयाधिकरणत्वम् अस्ति इति कृत्वा अस्माभिः विरोधः आगतः। इदानीम् आहवनीय ज्योति इत्यस्य आशयः कः? उदिते होतव्यम् अनुदिते होतव्यम् इति वा? तत्र अत एव युगपदवच्छेदे विरोधात् विकल्पः, विरोधः वास्तविकः। श्रवणवाक्यस्य निर्गुणवाक्यस्य च कश्चन आपाततः विरोधः प्रतीयते, अनन्तरं निर्गुणवाक्यस्य अस्माभिः अर्थान्तरं क्रियते। अतः यदि अर्थान्तरम् आदाय विचारः क्रियते तर्हि विरोधः कुत्रापि नास्ति। विरोधः प्राकृतगुणरहितः इति अस्य अर्थः। सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र तु ज्ञानादिविशिष्टः इत्यर्थः नैव विरोधः एव नास्ति। कदा विरोधः? आपाततः विरोधः दृश्यते, विरोधपरिहारक्रमः कश्चन भवति, तेन विरोधे शान्ते तमर्थमादाय विरोधाभावस्तु न चिन्तनीयः इति तेषाम् आचार्याः अत्र अपच्छेदन्यायः परस्य प्राबल्यं समर्थयति, न तु पूर्वस्य गतिकल्पनं क्रियते। निर्गुणश्रवणवाक्ययोः विरोधः आगतः, निर्गुणवाक्यस्य प्राबल्यं समर्थितं, सगुणवाक्यस्य गतिश्चिन्तनं। प्रकृते देहत्रपच्छेदशास्त्रस्य निमित्तशास्त्रस्य एवम् उद्गात्रपच्छेद निमित्तबोधकशास्त्रस्य प्रायश्चित्तबोधकशास्त्रस्य एवं विरोधशान्तिः भवद्भिर्न क्रियते। विरोधः अस्ति, परत्वात् इदं शास्त्रं प्रवर्तते, इदं शास्त्रं न प्रवर्तते। न प्रवर्तते कुतः? विरुद्धत्वात्। तथा च विरोधम् अंगीकृत्यैव परिहारः अत्र क्रियते। सगुणनिर्गुणवाक्ययोः अर्थान्तरकरणेन विरोधः शम्यते। अत्र तु सिद्धान्तेपि विरोधः अङ्गीकृतः, पूर्वपक्षेपि विरोधः अङ्गीकृतः। तर्हि कथं फलेन पूर्वं बाध्यते? बाधः कदा भवति? कदा भवति? अविरोधे बाधः भवति वा? तदा च पूर्वस्य अनुष्ठानं न भवति, न कर्तव्यं, विरुद्धत्वात्। सर्वस्य दक्षिणाकत्वम् अदक्षिणाकत्वं सर्वथा विरुद्धम् एकस्मिन् परिणामे। तथा च सर्वस्य दक्षिणा न दीयताम्, तच्छास्त्रं बाध्यते, अननुष्ठानम् इति किल सिद्धान्तः क्रियते।
तत्र यथा अर्थान्तरसगुणवाक्यस्य अर्थान्तरमादाय सावकाशत्वं वर्णयामः, अस्य वाक्यस्य प्रयोगान्तर अनुष्ठापकत्वं नाम सर्वथा अनुष्ठापकत्वं नास्ति, एतत् प्रयोगावच्छिन्न अनुष्ठानमेव नास्ति, तत्र तदंशं विहाय अनुष्ठापकत्व सामान्यं नास्ति इति नार्थः। अतः एवं ब्रह्मानन्दीये तथैव अस्माभिः सर्वथा अनुष्ठापकत्वम् अस्ति न इति चिन्ता न क्रियते। अस्मिन् यागे उभयप्रायश्चित्तवाक्यं प्रामाण्यम् अश्नुते न वा इति शङ्काया परं पूर्वं बाधते, परेण पूर्वस्य बाधः, अन्यत्र अवकाशोऽस्ति इति नैव अत्र परिहारः, अत्र बाधा एव निर्णीता। तथा च तस्य अत्र अन्यत्र अवकाशोऽस्ति इत्यादि चिन्ता नैव अत्र प्रवर्तते। अस्मिन् एकस्मिन् प्रयोगो विरोधो जातः, विरोधशान्तिः कथं? तस्य अन्यत्र अवकाशोऽस्ति, तस्मात् विरोधः शान्तः। किं शान्तः? अस्मिन् यागे एव, अस्मिन्नेव यागे अवकाशः उभयोः प्राप्तः, विरुद्धयोः। तदानीं चिन्त्यते नैव अस्य अवकाशः न दीयते, अस्य अवकाशः परस्य। आचार्याणाम् आशयः एवं भवति तर्हि यः अर्थः प्रतीयते तमर्थमादाय विरोधशान्तिः भवति किम् अन्यत्र च? नैव, अत्र अन्यत्र नैव पश्यति। अत्र तु निरवकाशत्वं सावकाशत्वं न चिन्त्यते, विरुद्धावेव, विरुद्धयोः परस्पर विरोधे परम् अनुष्ठीयतां, पूर्वं त्यज्यताम्। तस्मिन्नेव यागे भवति पूर्वस्य अन्यत्र नैव प्रश्नः। इदानीं विरोधः कथं शङ्कितः? आरब्धे यागे द्वयोः अनुष्ठानं कथं? परमनुष्ठीयतां, पूर्वं त्यज्यताम्। व्यासराज श्रीमच्चरणैः अत्यन्तवादः नास्ति इति उक्तं। अरे अत्यन्तवादः तदेव व्यतिकरणमिति चिन्तयामि अहं। व्यतिकरणमिति अत्यन्तवादः नात्र प्रसक्तः, तस्य अन्यत्र अवकाशः अस्ति वा न? अस्मिन् प्रयोगे उभयोः प्राप्तिरस्ति, विरुद्धं। तत्र किं क्रियताम्? पूर्वशास्त्रं त्यज्यताम्। अप्रमाणं शास्त्रम् अप्रमाणं नैव, पूर्वशास्त्रं त्यज्यताम्, तदेव। तथा च अत्र शास्त्रस्य प्रामाण्य अप्रामाण्यचिन्ता नाम शास्त्रं यथावस्थितार्थबोधकं वा न वा इति चिन्ता नाम अनुष्ठापकत्वं कस्य? अनुष्ठापकत्वम् अत्र सर्वथा लक्ष्यते, तस्य अन्यत्र अवकाशोऽस्ति। अरे अनुष्ठापकत्वं जातं, तेन विरोधः शङ्क्यते, अनुष्ठापकत्वमस्ति न वा इति। उत्तरमुच्यते अन्यत्र अनुष्ठापयति, किमिदम्? अनुष्ठापकयोग्यता या अस्ति तत् शास्त्रस्य सुरक्षितमस्ति। एतत् प्रयोगावच्छेदेन नैव प्रश्नः। युगपदवच्छेद क्रमेण अपच्छेदे एकस्मिन् प्रयोगे उभयोः अनुष्ठापकत्वं नैव सम्भवति, विरुद्धत्वात्। अतः पूर्वं प्रबलमिति पूर्वपक्षः, नैव उत्तरं प्रबलम्। उत्तरं शास्त्रम् अनुष्ठापकं, पूर्वम् अननुष्ठापकम्। एवञ्च अननुष्ठापकत्वरूप अप्रामाण्यम् अस्त्येव इति सिद्धान्तः। भवद्भिः व्यतिकरणम् उच्यते, तस्य शास्त्रस्य अन्यत्र अवकाशोऽस्ति, अतः अर्थभागो नास्ति, अर्थभागः नैव प्रसक्तः। आचार्य अत्र द्वयोरपि अप्रामाण्यं स्यात्, द्वयोरपि अप्रामाण्यं स्यात् तर्हि। अत्र उद्गात्रपच्छेदनिमित्तेन दक्षिणाहीनं यागं समाप्य पुनः प्रयोगान्तरं यत् क्रियते तत्र सर्वस्वदानमेव क्रियते खलु। तत्र सर्वस्वदानकरणे किं बीजम् इति चेत् पूर्वतनवाक्यमेव। तर्हि तस्य अनुष्ठापकत्वं यद्यपि एतदंशे नास्ति चेदपि तदंशे अवश्यम् अङ्गीकृतं, तत्र तु बाधः अस्त्येव इति। तर्हि कस्मिन् अंशे सर्वथा त्यागो नास्ति इत्युक्तौ अस्य यथा कथञ्चित् अनुष्ठापकत्वम् आगतमेव। यदि नास्ति चेत् तर्हि सर्वस्वदानस्य अवकाशः एव न स्यात् इति कृत्वा एव प्रयोगे नास्ति, नास्ति, बाधा एव जातः। तस्मिन् तु बाधा एव। तर्हि तदेव उच्यते। भवताम् इदं समाधानं सर्वस्वदानं प्रतिहर्तवच्छेदनिमित्त अनुष्ठानं। तच्च प्रतिहर्तावच्छिद्या तर्हि सर्ववेदसंसद्यादिशास्त्रेण प्रथमप्रयोगे प्राप्तम्।
तशास्त्रस्य प्रामाण्यं द्वितीयप्रयोगे रक्षितम् अत्र मम आक्षेपद्वयम् द्वितीयप्रयोगे यत् सर्वस्वदानं दीयते किं तत् प्रतिहत्रवच्छेदनिमित्तकप्रायश्चित्ततया अङ्गीक्रियते उद्गात्रवच्छेद प्रायश्चित्ततया अङ्गीक्रियते उद्गात्रवच्छेदप्रायश्चित्तं प्रतिहत्रवच्छेद प्रायश्चित्तबोधकं वाक्यं सर्वथा अनुष्ठानं स्यात् अपि च मयोक्तम् अत्र प्रसक्तिः प्रथमप्रयोग तयोर्विरोधोऽस्ति तयोर्विरोधोऽस्ति अन्यप्रयोगे अवकाशोऽस्ति प्रथमप्रयोगे अननुष्ठापकत्वरूपं प्रामाण्यं तस्मिन् अस्ति इत्यस्य द्वितीय अनुष्ठापकत्वमस्ति इति उत्तरं कथं स्यात् नಮ್ಮनेಯಲ್ಲಿ ನೀವು ಊಟ ಮಾಡಲ್ಲ ನನ್ನ ಆಕ್ಷೇಪ ನಮ್ಮನೆಯಲ್ಲಿ ನಾನು ಮಾಡ್ತೇನೆ ನಿಮ್ಮನೆಯಲ್ಲಿ ಮಾಡ್ಕೊಳ್ರಿ ನಮ್ಮನೆಗೆ ಅತಿಥಿಗಳಾಗಿ ಬಂದಿದ್ದೀರಿ ನಮ್ಮನೆಯಲ್ಲಿ ಊಟ ಮಾಡಿ ಎಲ್ಲ ನಮ್ಮನೆಯಲ್ಲಿ ಮಾಡ್ಕೊತೀನಿ ನಾನು ಸಮಾಧಾನ ಇದು ಹಾಗೆ ಪ್ರಥಮ ಪ್ರಯೋगे उभयो प्राप्तिरस्ति एकस्य परित्यागः अवश्यं कर्तव्यः यदि परित्यागः क्रियते तर्हि अनष्टापकत्वरूप प्रामाण्यम् आगतव्यः प्रश्ने ಅವತ್ತು ಇವರು ಗಣೇಂದ್ರಾವಳಿ ಶಾಸ್ತ್ರಿಗಳು ಮಾಡಿ ಈ ಪ್ರಶ್ನೆ ಹೇಳ್ರಿ ನೀವು ದ್ವಿತೀಯ ಪ್ರಯೋಗದಲ್ಲಿ ಶತದಕ್ಷಿಣ ಕೊಟ್ಟಿದ್ದೀರಿ ಇದು ಉದ್ಗಾತ್ರವಚ್ಛೇದದ ಪ್ರಾಯಶ್ಚಿತ್ತ ಪ್ರದೇವತ್ರವಚ್ಛೇದದ ಪ್ರಾಯಶ್ಚಿತ್ತ ಅಂತ ಹೇಳಿ ನಾನು ಹೇಳ್ತೇನೆ ಹೇಳಿ ಚಾಲೆಂಜ್ ಮಾಡಿ ಹಾಗಾದ್ರೆ ಉದ್ಗಾತ್ರವಚ್ಛೇದ ನಿಮಿತ್ತಕವಾದ ಶಾಸ್ತ್ರದ ವಾಕ್ಯ ಇರೋದು ಕೇವಲ ದಕ್ಷಿಣಾಹೀನ ಸಮಾಪ್ತಿ ಚೇತ್ नैव दक्षिणाशीन क्षीणं समाप्य द्वितीय प्रयोगः कर्तव्यः तत्र पूर्वस्मिन् दास्यं स्यात् पूर्वस्मिन् दास्यं स्यात् किं दास्यं स्यात् पूर्वस्मिन् प्रत्यर्थप्रच्छेदः जातः पूर्वस्मिन् प्रथम आरम्भे यद्दास्यं तद्दास्यं स्यात् प्रोक्तं तेन पूर्वस्मिन् दानयोग्यतया यत् प्रसक्तं तद्दास्यं स्यात् तद्दानेन किं भवति उद्गात्रवच्छेदनिमित्तकप्रायश्चित्तम् अनुष्ठितं यदि द्वादशतं तत्र दीयते तर्हि नैव प्रायश्चित्तं समाप्तम् एवञ्च पूर्वस्मिन् दास्यतया प्रसक्तं शतदक्षिणा नैव सर्वस्वमेव प्रसक्ति प्रापकं तु इदमेव यदि प्रतिहर्तावच्छिद्यात् तर्हि सर्ववेदं दद्यात् तर्हि तस्मिन् प्रयोगे तस्य अवकाशः नास्ति अस्मिन् प्रयोगे कस्य शास्त्रस्य अनुष्ठापकत्वं किमुत्तरं दत्तं प्रथमप्रयोगे कस्य शास्त्रस्य अनुष्ठापकत्वं प्रथमप्रयोगे तु उद्गात्रपच्छेदस्य निमित्तकप्रायश्चित्तबोधकवाक्यस्य एव अनुष्ठापकत्वम् अन्यस्य अनुष्ठापकत्वं नास्ति तर्हि अननुष्ठापकत्वरूपप्रामाण्यं अదే सर्वथा अनुष्ठानत्वं नास्ति सर्वथा अनुष्ठानमेव तत्र सर्वथा द्वितीय प्रयोगे यदि प्रतिहर्तावच्छिद्य नैव उद्गात्रवच्छेद प्रायश्चित्तं तत् परन्तु तस्य प्रामाण्यं नैव रक्षितं किन्तु प्रतिहर्तावच्छेदनिमित्तकं प्रायश्चित्तमपि अनुष्ठितम् इति मन्यन्ते भवन्तः नैव इदं यत् द्वितीयं यत् अन्यत्र प्रामाण्यं एतत् मैक् संशोधनमन्दिरस्य कृते अस्ति मम समीपे एतदेव अस्ति इदं मदीयम् इति मया ज्ञातं मदीय मैक् अत्र वादितं मद्गृहे अस्ति अत्र वादितं मद्गृहे अस्ति अत्र वादितमिति कृत्वा अन्यत्र नास्ति इति नैव उच्यते अतः एव वाद्यबालकभावः शास्त्रयोः नोच्यते अस्माभिः शास्त्रयोः वाद्यबालकभावः अप्रमाणं स्वीकृत्य नोक्तं तदेव प्रदत्तं प्रमाणयोः वाद्यबालक प्रत्यक्षस्य प्रामाण्यं वा आगमस्य प्रामाण्यं वा इति प्रसक्तं सङ्गतः इति प्रत्यक्षं प्रमाणं वा नेयनानास्ति इति आगमप्रमाणं वा सः वदति परेण पूर्वं वाच्यते वयं वदामः पूर्वं वाचकम् अत्र परेण पूर्वं वाच्यस्य दानस्य नाम सर्वसुदानं तावत् ब्रह्मयोगि एव उक्तव्यं तथा उक्तं च ब्रह्मसिद्धो इदं प्रस्तुतमासीत्
तत्र आगमयोरेव वाच्यवादः चिन्तितं तर्हि तत्र परिहारः तस्मात् सः अत्यन्तं चिन्तनीयमस्ति विषयः यदि सर्वथा बाधः उच्यते तर्हि तत्र यद्दत्या अत्र पूर्वयागे प्रसक्तः तपसदक्षिणाः तत् कुतः दीयते कुतः इत्युक्तौ तस्य अनुष्ठापकत्वेन अत्यन्तं फलितत्वात् तस्मिन् प्रयोगे तत् अत्यन्तम् अननुष्ठानम् द्वितीयप्रयोगे तत् अनुष्ठापकं नैव एतदनुष्ठापकम् द्वितीयः उद्गात्रपच्छेदवाक्यं तस्य अनुष्ठानं पूर्वस्मिन् दास्यं स्यात् पूर्वस्मिन् प्रयोगे यत् दास्यतया प्रसक्तं किं प्रसक्तं तथा च यथा दक्षिणायाः बाधाभावचिन्ता न द्वितीयप्रयोगे सर्वस्वज्ञानं केन प्रमाणेन भवति क्रियते अदक्षिणाकं दृष्ट्वा पुनरीयेत एतदस्ति परम्परया कारणं भवति तत्र नैव वदामः अनुष्ठानं किं शास्त्रमधिकृत्य पूर्वस्मिन् भिन्नं पूर्वस्मिन् दास्यं भिन्नं तच्छास्त्रमस्ति अत्र किं वक्तव्यं पूर्वस्मिन् प्रयोगे तत्र सर्वसदक्षिणा प्रसक्तानां तत्र अत्यन्तबाधः इति उच्यते अन्यत्र यथा केवल उद्गात्रपच्छेदः भवति तत्र यथा केवल द्वादशरूपा एव दक्षिणा दीयते एवम् अत्रापि दीयते कुतः अत्र सर्वसदक्षिणा दीयते द्वितीयप्रयोगः किं शास्त्रं दृष्ट्वा भवद्भिः अनुष्ठीयते तादृशशास्त्रं दृष्ट्वा एव आदर्शेण वर्तते तादृशशास्त्रं दृष्ट्वा एव प्रवर्तते परं तत्र तादृशशास्त्रं दृष्ट्वा अन्यत्र तथा न प्रवर्तते अत्र तथा प्रवर्तते शास्त्रम् अनुष्ठापकं नैव जातम् उभयं मिलित्वा अत्र केवलम् उद्गात्रपच्छेदकवाक्यं यदि स्यात् तर्हि सर्वसुदानस्य प्रसक्तिरेव भवति अतः उद्गात्रपच्छेद निमित्तक प्रायश्चित्त प्रापक वाक्यस्य इदमपि वाक्यं सहकारी भवति एवञ्च सहकारित्वं यदि अङ्गीक्रियते सर्वथा सम्पूर्णतया यथा उद्गात्रपच्छेद निमित्तक वाक्यस्य अनुष्ठापकत्वं तादृशं नास्ति चेदपि परन्तु किञ्चित् सहकारित्वम् अस्ति इत्युक्तौ किञ्चित् अनुष्ठापकत्वम् अस्ति इति अङ्गीकृतं यदि न तर्हि सहकारित्वम् इत्यस्य अर्थः नास्ति किल श्वेताम् एकः दोषः मया उक्तः तच्छास्त्रं प्रथमप्रयोगे वदति प्रथमप्रयोगे सर्वथा अनुष्ठाप्यते अयं तु मुख्यो विषयः द्वितीयप्रयोगे यद्यपि सर्वस्वदानं क्रियते तत्र प्रतिहत्रप्रच्छेदनिमित्तबोधकं वाक्यं सहकारी इति अङ्गीकुर्मः परन्तु अनुष्ठापकवाक्यं किं नाम एतत् सहकृतम् एतत् न तु तच्छास्त्रं तदेव सहकारी यत् तद् कार्यजनकं न भवति पुराणपितुः यथा घटजनकत्वं नास्ति सहकारित्वमस्ति घटजनकत्वं नास्ति तद्वत् अनुष्ठापकत्वम् अस्ति जलादिकमेव बीजस्य जलादिकमेव सहकारी भवति इदं वाक्यं पुराणपितुः अन्यथा सिद्धं तथा ಇದು ಮುಖ್ಯ ಅಲ್ಲ ನಮಗೆ ಎರಡನೇ ಇದರಲ್ಲಿ ಅವಕಾಶ ಕೊಟ್ಟಿದ್ದೇವೆ ಅನ್ನೋದು ಅರ್ಥ ಸಮಪ್ರಯೋಗದಲ್ಲಿ ಅನನುಷ್ಠಾಪಕತ್ವಂ ಸರ್ವಥಾ ಸ್ವೀಕೃತ ಏವಂಚ ಪರೇಣ ಪೂರ್ವಂ ವಾಚ್ಯತೆ ನಿರವಕಾಶ ಏವ ಸಾವಕಾಶತ್ವಂ ನಾಸ್ತಿ सिद्धान्तस्य साम्यमपि वक्तुं शक्यते नाम विवक्षाभेदेन वैषम्यमपि वक्तुं शक्यते नाम विवक्षाभेदेन एवञ्च साम्यं कृत्वा सः वदति वैषम्यं कृत्वा वक्तः तदेव उक्तं न्यायद्वारे एवञ्च उच्यता एवञ्च तस्मात् नैव भवति इति नैव उच्यते भवता भवद्भिः निगमनं किं कृतम् अपच्छेदन्यायस्य इदं विषमं न तु समम् एवं
तत्तु समं विषममपि भवति भवति। सममपि उक्तं भवति विषममेव समं न भवति तस्मात् अयं दृष्टान्तः नैव वक्तव्यः इति भवता एकस्मिन् न्याये अनेके अंशाः भवन्ति एकमंशमादाय साम्यम् सः अंशः न अङ्गीकृतः भवति सर्वथा आचार्य एवमस्ति अपच्छेदन्यायस्य संसारस्तु यत्र कर्तव्यः द्वयोः वाक्ये प्रमाणयोः निरपेक्षयोः एव यत्र प्रवृत्तिः तत्र अपच्छेदन्यायः इति तत्र शास्त्रे शास्त्रदीपिकादिषु निरूपितमस्ति तादृशनिरपेक्षत्वं तु अत्र नास्ति प्रत्यक्ष आगमयोः निरपेक्षतया प्रवृत्तिरिति तु नास्ति प्रत्यक्षम् अपेक्षैव आगमस्य वा मिथ्यात्वानुमानस्य वा अथवा मिथ्यात्व आगमस्य वा प्रवृत्तिरस्ति परं तत्र अपच्छेदन्याये तु द्वयोः निरपेक्षयोः उत्पत्तिरस्ति अतः अत्र तु तत्र तु वैषम्यम् अस्ति इति तु अवश्यं वक्तुं शक्यते अतः तस्मिन् पक्षे किम् आलोचनीयम् इत्युक्ते कम् एकमंशमादाय अत्र साम्यमस्ति इति तेन वादितम् एकमंशं तर्हि अंशभेदः अङ्गीकृतः भवद्भिः सत्यं भोः सर्वथा साम्यं सः अंशः अस्माभिः खण्ड्यते इति प्रतिज्ञातं भवद्भिः साम्यं नास्ति वैषम्यमेव अस्ति यदि भवतां पक्षोऽपि समीचीनः अस्माकं पक्षोऽपि समीचीनः इति उच्यते चेत् न मम कोलाहलस्य प्रसक्तिः अपि च भवद्भिः किमुक्तं निरपेक्षतया उत्पन्नयोः एव विचारः नेहना नास्ति किञ्चन इति श्रुतिः प्रत्यक्षम् अपेक्ष्य प्रवृत्ता कथम् अनानि सा श्रुतिः सा प्रलयकाले प्रवर्तते सृष्टिकाले प्रवर्तते प्रत्यक्षं दृष्ट्वा नैव श्रुत्या उक्तं तथा च अनानित्वात् श्रुत्यपेक्षा प्रत्यक्षस्य न प्रत्यक्षस्य श्रुत्यपेक्षा न कुतः प्रत्यक्षं निश्शृङ्खलं प्रवर्तते बालानां यदा श्रुतिं पठामः तदा विरोधः परिस्फुटति एवञ्च अत्रापि निरपेक्षयोरेव प्रवृत्तिः तत्रापि निरपेक्षयोरेव आचार्यैः एव उक्तं पूर्वं मया वक्तव्यमस्ति प्रतियोगिग्राहकतया अथवा प्रत्यक्षं त्यज्यतां सगुणनिर्गुणवाक्ययोः सप्रपञ्चनिष्प्रपञ्चवाक्ययोः द्वयोरपि अनादित्वात् तथापि प्रतियोगिप्रसक्तिः अपेक्षते एव निषेधवाक्यत्वादस्य तथा च वक्तव्यमिति मन्ये यतः श्रुतिः किमपि अपेक्षा श्रुतिः इति न श्रुतेः वाक्यस्य मर्यादा तावद् वर्तते वाक्यमर्यादया अर्थज्ञानवेलायां तत्र लोकमर्यादाम् अनुसृत्य एव वयं गच्छामः अपेक्षा प्रवर्तते इति नैव अपेक्षा नाम अपेक्षा प्रवर्तते इति नैव वक्तव्यं तज्जन्यबोधे तु अपेक्षा भवत्येव भवद्भिः यद्दृष्टमस्ति तत् किमपि नास्ति इति वदतु सः भवन्तः भवन्तु वा भवद्भिः दृष्टं किञ्चित् अस्ति वा न वा सा श्रुतिः वदति एतद् ನೀವು ನೋಡ್ತಾ ಇದ್ದೀರಿ ಅದಕ್ಕೋಸ್ಕರ ನಂಬರ್ ಇದ್ದೇನೆ ಅಂತ ಯಾರು ಬಂದಿದ್ದಲ್ಲ ವಿಶೃಂಖಲ ಪ್ರವರ್ತದೆ ಅಪೌರುಷೇಯ ಅದು ಶ್ರುತಿ ಏನು ಬರೆದಿದೆ ಅನ್ನೋದು ಯಾರಿಗೂ ಗೊತ್ತಿಲ್ಲ ಅರ್ಥ ನಿರ್ಣಯ ಮಾಡ್ಲಿಕ್ಕೆ ಹೊರಟವ್ರು ನಾವು ಕಿಮಪಿ ಅಪೇಕ್ಷೆ ನೈವ ಪ್ರವರ್ತನೆ ಅದರಿಂದ ಅದು ಎತ್ಕಿಂಚಿದ ದೇವರಿರ್ತಾನೆ ಅಂತ ದೇವ ಶ್ರುತಿಯು ಸರ್ವೋತ್ತಮ ಅಂತ ಹೇಳಿದ್ದಲ್ಲ ಅದು ಸರ್ವೋತ್ತಮ ಅಂತ ಹೇಳ್ತಾ ಅದು ದೇವರಿರ್ತಾನೆ ಅಂತ ಇಟ್ಕೊಂಡು ಅದು ಹೊರಟಿದ್ದಲ್ಲ ಶ್ರುತಿ ಪ್ರವೃತ್ತಿ ಹಾಗೆ ಅಲ್ಲ ನಿಷೇಧ ಮಾಡಬೇಕಾದ್ರೆ ಹೇಳ್ಬಾರ್ದು ಇಲ್ಲದೆ ಪಂಚತಾಡೆ श्रुतेः प्रवृत्तिर्नाम कायित् श्रुतेः प्रवृत्तिर्नाम अर्थज्ञापकत्वमेव नान्यत् अस्ति अर्थज्ञापकत्वञ्च प्रतियोगिज्ञानादिना न भवति अतः श्रुतेः प्रवृत्तिं प्रति प्रत्यक्षतापेक्षता भवति इति एवम् तद् मीमांसकैः इदमुक्तं लोकतः पूर्वप्रवृत्तिम् अङ्गीकृत्य अपूर्वविरुद्धं परिस्थापयन्ति लोकतः अपि स्वाध्यायम् अध्येतव्यः इति अयं विधिः प्रयोजनार्थज्ञानं प्रति अध्ययनं कारणम् इति अयं कार्यकारणभावः लोकतः पूर्वप्रवृत्तिः लोके तु सिद्धम् अन्वयव्यतिरेकबलात् ज्ञानं प्रति अध्ययनं कारणम् इति लोकतः सिद्धं परन्तु लोकतः पूर्वप्रवृत्तिम् अङ्गीकृत्य एते नाम पूर्वप्रवृत्तिः नाम अनादित्वात् अङ्गीकृत्य न तु अपेक्षा इति अपेक्षया अङ्गीकृत्य वदन्ति इति अस्ति मीमांसायाम् अस्तु अत्र नाहम् अधिकं भाषे पूज्याः सम्भाषन्ते एतेन
एकं धैर्यं सम्प्राप्तमस्ति। उभयोः समावेशः जातः। उद्देश्यं तावत् परस्परं विद्यापीठयोः सम्बन्धः विशिष्य अभिवर्धेत इति उद्देश्यमस्ति। एतेन साकं छात्राणां बुद्धिः बहुमुखं चिन्तयेत्। इदानीं तत्त्वोद्योतमत्र आगतम्। यतो जीवनं कदाचित् तस्मिन् वर्षे परीक्षा दीयते, तदनन्तरं तदधः गच्छति। भैरवजीवनविषयः आगतः। विष्णुतत्त्वनिर्णयः न स्पृष्टः, परन्तु तद्व्युत्पत्तिः अत्र किञ्चित् कर्म करोति। एवं पूर्वम् अधीतस्य निरन्तरम् उपयोगः भवेत्। यत् अमरकोशः अधीतः सोऽपि अत्र उपयोगाय कदाचित् भवति। एवं छात्राणां मनसि इदं भवेत्, पूर्वं यद्यदधीतं तत्तथैव सोपानरूपेण भवेत्। तत्सोपानं दूरं गच्छति चेत् पुनः अधः उपरि गतागतं कथं कर्तुं शक्यते। अतः छात्रान् अपि च कदाचित् पठितम् अन्येन उच्यते चेत् तदा स्मर्यते, ओ इदं वक्तव्यमासीत् मया इति। एतादृशगोष्ठ्यः यदि भवन्ति एतादृश्यः, तर्हि तदा पूर्वमधीतं समये स्फुरन्ति। इदमपि एतस्य प्रयोजनमस्ति। अतः चत्वारः छात्राः अत्र न्यायामृते अधीयानाः, अस्माकम् अन्तिमवर्षे अधीयानाः छात्राः। अत्र अध्यापकस्य विशेषस्फूर्तिर्नास्ति। एते एव छात्राः इमं कार्यक्रमं कदाचित् वयं बाल्ये दृष्टवन्तः, एतत् कुर्मः इति स्वयं ते यदा आगत्य पृच्छन्ति तर्हि अवश्यं क्रियताम्, परन्तु गुरूणां सान्निध्यं भवेत् इति एतावदेव मया उक्तमासीत्। अत्र विशिष्य यदि हरिदासभट्टाचार्याः अत्र न उपविशन्ति तर्हि एतस्य एतादृश जोष् न भवति। अपि च एतत् 4 समाप्यते। छात्राणां सर्वेषां विशिष्य इतोपि विज्ञातव्यमस्ति, एवं चिन्ता कर्तव्या इति मार्गदर्शनं तेषां चिन्तया तेषां वचनेन च भवितुमर्हति। अतः तेषां सान्निध्यम् अस्माभिः एतादृशगोष्ठीषु विशिष्य अपेक्षते। पूज्याः समागताः। अत्र आचार्यः रघुवीराचार्यः छात्रान् सम्यक् सज्जीकृत्य समाहितवन्तः। विशिष्य अस्मासु सर्वेषु स्निह्यति आचार्यः रघुवीरः। स्वयम् अग्निहोत्री अस्ति। औपासनादिकं करोति। कर्मणि महती निष्ठा, एवं ज्ञाने महती निष्ठा। आचार्ययोः अभिमानम् अस्ति विशेषतः, तदेव एतेन साकं विद्या ददाति विनयम् इति न्यायस्य एषः दृष्टान्तः भवितुमर्हति। तादृशः अत्र आनीतवान् छात्राः अत्र संस्कृते निर्दुष्टं परिभाषन्ते। बहु सन्तोषः। कदाचित् यदा पाठादिः संस्कृते भवति, स्वयमपि संस्कृते चिन्तनं वदन्ति, तेन साकं स्वयमपि सम्भाषणादिकं संस्कृते कुर्वन्ति, तदा ज्येष्ठाः आचार्याः यत्र उपविष्टाः तत्रापि निर्दुष्टं संस्कृतम् आगच्छति। अन्यथा संस्कृते सम्यक् सम्भाषणं सम्यक् कुर्वन्ति, परन्तु अध्यापकाः सन्ति चेत् क्लेशम् अनुभवन्ति। अतः निरन्तरं संस्कृतमयं वातावरणम् अपेक्ष्यते एतादृशगोष्ठी भागस्वीकारार्थम् इति। इदमपि छात्राः अत्र स्वस्य उपदेशरूपेण स्वीकुर्युः इत्युक्त्वा मदीयवाक्यं विरमामि। इतोपि आचार्यः किञ्चित् एतद्विषये वदेयुः इति आवश्यकम्। तर्हि अस्याः गोष्ठ्याः अत्र उपसंहारो भवति, परन्तु छात्राः किम् अत्र धन्यवादं वदन्ति। गर्भिणी गर्भं गृहीत्वा न गच्छेत्, गर्भ इव संवृतो गर्भिणी, प्रश्नः गर्भसदृशः। न्यायमतकारः अत्वासेति परं शास्त्रं, मृणमृत इति पूर्वं शास्त्रम्। अतः पूर्वमपि परस्य बालकं भवति इति उक्तं। तदनन्तरम् अद्वैतसिद्धौ आंशिकपौर्णत्यम् उच्यते इति कृत्वा अर्थतस्तु प्रथमतः निषेध्यसमर्पकत्वात् प्रथमतः एव अत्वासेत्, तदनन्तरं मृणमृत इति उक्तम्। अतः तस्यैव फलत्वमस्ति इति उक्तं। तदनन्तरं पुनः तरङ्गिन्यं किमुक्तमिति चेत् तत्र पाठकृतक्रमः एव आश्रयणीयः इति उक्तः। तत्र किमुक्तम् इति चेत् पुरस्तादपवादाः अनन्तरं यदि वदन्ति नूतनानि इति उक्तं। सः तेन न्यायेन अत्र पाठक्रमः एव अवश्यम् अङ्गीकरणीयः। अतः पाठक्रमस्तु पूर्वमेव बाधकमस्ति इति उक्तं, परन्तु अत्र सः न्यायः एव अत्र न प्रवर्तते। पुरस्तादपवादन्यायः कदा भवति, यदि वाद्यशास्त्रं द्वयं भवति तर्हि न्यायेन उत्तरं वक्तुं शक्यते।
अत्र अत्र तु नक्त्वासीत् एकमेव अस्ति तरङ्गिणी दृष्टा तरङ्गिण्यामेव उक्तमस्ति न्यायसद्भावात् पाठक्रमः आश्रयः। अतः पाठक्रमेण तु पूर्वमेव बाध्यं पादकशास्त्रं पूर्वमेव अस्ति। अतः प्रत्यक्षस्यापि पूर्वत्वेपि तदेव तरङ्गिणीकाराः पुरस्तादपवादन्यायं किमर्थमत्र आनीतवन्तः तदेव इत्येव उक्तमस्ति तावदेव पाठक्रमः आश्रयणीयः। तत्र इदं निमित्तं भवति न पुरस्तादपवादन्यायः तदा वक्तुं शक्यते चेत् यदा क्रमः पाठक्रमः आश्रयते तर्हि वा न्यायः भवति। अतः पाठक्रमः आश्रयणीयः इति तैः उक्तम्। अतः पूर्वं बाधकं भवति इति उक्तम्। अतः न्यायः एव अत्र न प्रवर्तते। एकस्मिन् अंशे नियमसञ्चारः कर्तुं शक्यते। पुरस्तादपवादः अनन्तरं निपादन्ते इत्यंशस्तु वर्तते किल। सर्वत्र सः न्यायः सम्पूर्णतया योजयितुं न शक्यते चेदपि व्याकरणे कुत्र कुत्र अयं न्यायः सर्वत्र समीचीनं साम्यं नोक्तं तत्र पूर्वमपि परं बाधते। पाठक्रमः एव आश्रयणीयः। अयं क्लेशः छात्रेण पुरस्तादपवादाः इति काचन परिभाषा परिभाषेन्दुशेखरे दृश्यते। तस्याः परिभाषायाः अनेके दृष्टान्ताः तत्र दृश्यन्ते। अयञ्च तस्य दृष्टान्तः न भवति इत्यपि स्पष्टम्। अतः कथं तरङ्गिणीकाराः इमां परिभाषां तत्र नीतवन्तः इति तु प्रश्नः अस्ति। द्रष्टव्यं तत्र कथमिति नाम समग्र बहुशः तत्र पुरस्तादपवादन्यायेन इति प्रयोगः तावानेव अस्ति समग्रः नोक्तः। अतः आचार्योक्तरीत्या पुरस्तादपि उत्तरत्र पुरस्ताद् विद्यमानः उत्तरस्य बाधकः भवति मास्तु अपवादत्वेन वादम् इति उच्यते। अहं पुरस्ताद् इति उक्तं चेत् सः न्यायः एव स्वीकार्यः। व्याकरणशास्त्रे तादृशं केवलम् अपवादत्वेन इति नास्ति किल। निरवकाशत्वात् नाम अपवादः। तत्र तु निरवकाशसावकाशभावस्य विचारः नास्ति। पूर्वस्य परबाधकत्वं कथम् इति परिभाषा नाम एका एव परिभाषा अस्ति, अन्यपरिभाषा नास्ति। सावकाशनिरवकाशे बाध्यबाधकभावविचारपरिभाषा अन्या वर्तते। पूर्वप्रभावेन बाध्यबाधकभावविचारपरिभाषा तु एका एव। तत्र एकम् अंशम् आदाय अत्र समन्वयः कर्तुं शक्यते। सर्वांशमादाय समन्वयः इति नास्ति। अस्य अभिप्रायः एवं यथा परं बाधते तथा पूर्वमपि बाधते इत्यत्र व्याकरणे दृष्टान्तो अस्ति। पूर्वं बहु वा एकं वा इत्यत्र नैव चिन्तनं। परस्य पूर्वमपि बाधकं भवति इति व्याकरणे दृश्यते। न्यायने परिभाषा नैव उल्लिखितम्। अनेन न्यायेन पूर्वमपि परं बाधते। परिभाषा नैव उच्यते। तदेव उक्तं न्यायः नाम तादृशपरिभाषा सिद्धा काचन युक्तिः। इदानीम् असञ्जातविरोधित्वन्यायः इत्युक्तौ कः न्यायः उच्यते? तत्र न्यायः स्वीक्रियते तावदेव, न तु तत्र यथा वर्तते तत् सर्वम् अत्रैव भवेत् इति न। परं पूर्वं बाधते एवम् अत्र न्यायः पूर्वं परं बाधते। तत्र तदेव इदानीं तरङ्गिणी तदेव स्थापनं कर्तुं नाम पूर्वस्य बाधकत्वं कथं भवति चेत् अनेन न्यायं भवति इत्येव तत्र सिद्धान्तः करणीयः। परं तत्र केवलं तादृशं न्यायेन यदि अत्र उत्तरं दीयते तर्हि तत्र व्याकरणस्य कश्चन पुरस्तादपवादन्यायेन बाधः व्याकरणशास्त्रे प्रसिद्धः इति वक्तव्यं स्यात्। परं तत्र सूत्रस्य पूर्वत्वे तत्र बाधकत्वं वर्तते कुतः उक्तं? तत्र एतदपि तत्र साधनीयं वर्तते। तदपेक्षया रागमस्ति निच्च अनेकाचित् सर्वस्य इति तेनैव सम्भवति। अनया परिभाषया बाध्यते परिभाषसिद्ध न्यायेन बाध्यते। अत्र तरङ्गिणीकारैः परिभाषया बाध्यते इति न उच्यते। परिभाषा सिद्धो यो न्यायः पूर्वं परं बाधते तन्न्यायेन पूर्वमपि परं बाध्यते। एतावत्पर्यन्तं
इयं वाक्यार्थसभा समीचीनतया सम्पन्ना। अत्र अनेके विद्यार्थिनः उत्साहेन भागं समगृह्णन्। इदानीम् अस्याः सभायाः अन्तिमघट्टः। हरि आचार्यान् कृते प्रांशुपालाः सत्यनारायणाचार्याः फलसमर्पणं कुर्युः। सर्वैव फलं एवं गुरुवाचार्याः रघुवीराचार्यान् कृते फलसमर्पणं कुर्युः इति प्रार्थये। सङ्घस्य कृते काचन प्रार्थना एवं आचार्याणां सूचयामि। इयं सभा अस्मिन् वर्षे इदं प्रथमतया स्थापिता। वर्षस्य त्रिवारम् एतादृशी सभा चतुर्दश्यां स्यात्। एकवारं चेत् भवतां विस्मृतं भवति। त्रिवारम् आरम्भे मध्ये अन्ते। तदनन्तरं भवतां कुतूहलं जायते प्रतिचतुर्दश्यां भवतु इति। एषः वाक्यार्थकोलाहलः वर्षस्य एकवारं नैव, आरम्भे मध्ये अन्ते न्यूनातिरेकं त्रिवारं भवेत्। तदा वाक्यार्थे परिणता भवन्ति। वाक्यार्थस्य अवकाशः नास्ति इति नैव चिन्त्यताम्। भवतां बुद्धिः तीक्ष्णतां लभति। भवद्भिः या सज्जीकृता इतः पूर्वं ततो अधिकाः विचाराः अत्र आगताः। तदर्थं भवद्भिः अत्रैव आलोच्य केचन विषयाः उक्ताः सन्ति। तादृश शिक्षणम् इतो लभ्यते। वादे वादे जायते तत्त्वबोधः। अहं सत्यं वदामि अनुभवेन। मया मणिद्राविडशास्त्रिणः पुरतः यः वादः जातः तेन अद्वैतसिद्धान्तस्य स्पष्टता जाता। तावत्पर्यन्तम् अद्वैतसिद्धान्तोऽपि अस्माभिर्बोधनीयः, तत्खण्डनमपि अस्माभिरेव कर्तव्यम् इत्यासीत्। परन्तु अस्मदनधिगतम् अद्वैतसूक्ष्मं तेन अधिगत्य तत्र का चिन्ता, तत्र किमुत्तरम् इति मया बहुशः चिन्तितवती। तत्तु वादस्य अत्रापि भवद्भिः अपूर्वम् अनेके विषयाः जाताः स्युः। सः षण्णां परिश्रमः एकस्य न जायते। तत्तु वादकथायाः संघस्य आशयः प्रतिचतुर्दश्यां भवेत् इत्येव सत्यनारायणाचार्याः एवं इदानीं हरियाचार्याणां धन्यवादाः समर्पन्ते। सर्वेभ्यः धन्यवादाः समर्पन्ते। सर्वेषां धन्यवादाः। तपस्साध्याय शुश्रूषा कृष्णपूजा ततं मुनिं विशेषमिष सम्बन्धे